हा, तर्हि कृदन्ताः शब्दः वा कृदन्तानि पदानि इति विषये यदि किञ्चित् प्रथमं पुनस्मारणं करोमि। प्रथमं वदन्तु वाक्यम् इत्युक्ते किं? कोऽपि वक्तुं शक्नोति वा? वाक्यं तस्य डेफिनेशन्। शब्दानाम् अर्थपूर्ण समूहः। हा, शब्दानामेव वा पदानां? पदानां। हा, पदानां हा, पदम् इत्युक्ते किम्? सुप्तिङ्गन्तं पदम्। हा, सुप्तिङ्गन्तं पदम् इत्युक्ते पदं यदि कोऽपि तत् प्रातिपदिकम् इति पदं न, प्रातिपदिकम् इति मूलशब्दः तत् पदं न भवति। पदं भवितुं तस्य कृते कस्यापि तु प्रत्ययस्य योजना करणीया एव भवति, तेन एव पदं भवति। सुप्रत्ययस्य योजनेन सुबन्तं भवति वा तिङ् प्रत्ययस्य योजनेन तिङन्तं भवति। तर्हि किन्तु केवलं पदानां समूहः इति अपि नास्ति। किमत्य अनन्तरं किम् आवश्यकम्? अन्वितानां पदानां सम्बन्धः अपि भवेत् परस्परं, परस्परं तेषु सम्बन्धः अपि भवेत्, परस्परम् अन्वितानां पदानां समूहः इति वाक्यं भवति। पदं पदं पदम् इति वाक्यं, पदम् इत्युक्ते सुप्तिङन्तं पदं, तुक् प्रत्ययन्तः शब्दः वा तिङ्प्रत्ययः तेषामेव पदसंज्ञकाः, ते एव पदसंज्ञकाः भवन्ति। तर्हि वाक्ये अन्यत् किमपि नास्ति। संस्कृते वाक्ये पश्यामः तर्हि तत्र केवलं सुबन्तं भवेत् वा तिङन्तमेव भवेत्, अन्यत् किमपि नास्ति। संस्कृते किमपि अधिकं नास्ति। संस्कृतमित्युक्ते किं? सुबन्तं तिङन्तं पदं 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 पदम् अन्यत् किमपि संस्कृते नास्ति। ते पदानां समूहः इति वाक्यं, पुनः न केवलं पदानां परस्परम् अन्वितानां पदानां समूहः इति अपि न, परस्पराम् अन्वितानां पदानाम् अर्थपूर्णः समूहः इति एव वाक्यम्। अर्थपूर्णः अपि भवेत्। उदाहरणार्थं यदि वयं पश्यामः, बालः पाठं पठति, अत्र सुबन्तं बालः पाठम् इति सुबन्तं नामपदं, पठति इति तिङन्तं, तर्हि एतेन वाक्यम् अर्थपूर्णं वाक्यं भवति। तर्हि एतत् सर्वे जानन्ति, केवलं पुनस्मरणार्थम् उक्तवान्। तर्हि वाक्यनिर्माणार्थं किम् आवश्यकमस्ति? पदानाम् आवश्यकता अस्ति। पदानाम् इत्युक्ते सुबन्तः भवेत् वा तिङन्तः भवेत्, सुबन्तः तथा तिङन्तः, तेन एव वाक्यनिर्माणार्थं पदानाम् आवश्यकता भवति। किन्तु पदं निर्माणार्थं किम् आवश्यकं? तत्र पदनिर्माणार्थं, पदम् इत्युक्ते वयम् उक्तवन्तः सुबन्तः तथा तिङन्तः, तर्हि सुबन्तात् पूर्वमपि प्रातिपदिकस्यापि निर्माणं भवति। तत् पदनिर्माणार्थं तत्र प्रत्ययाः आवश्यकाः। बहवः प्रत्ययाः सन्ति, तेन मूलशब्दः, तस्य मूलशब्दः यः अस्ति, मूलशब्दः इत्युक्ते मूलधातुः वा प्रातिपदिकं, तस्य प्रत्ययस्य योजनेन नूतनशब्दानां निर्माणं भवति। पुनः नूतनशब्दाः ये भवन्ति ते पुनः एकवारं धातु भवति वा प्रातिपदिकं भवति, पुनः वाक्ये गन्तुं सुबन्तम् एव भूत्वा एव वाक्ये गन्तुं शक्नुवन्ति। वयं जानीमः त इति एकः प्रत्ययः, तादृशः कति प्रत्ययाः सन्ति तत्र इति वयं पश्यामः। प्रत्ययः इति एकं सूत्रमस्ति 3.1.1, अधिकारसूत्रमस्ति एतत्। तर्हि एतस्य सूत्रस्य अनन्तरं यानि सूत्राणि सन्ति, तेषां कृते प्रत्यय इति अधिकारसूत्रमस्ति। गतवर्गे अहम् उक्तवान् अधिकारसूत्रम् इत्युक्ते किम्। तर्हि एतस्य अधिकारे अनन्तरं यानि सूत्राणि आगच्छन्ति तानि सर्वाणि प्रत्यय इति तत्र अस्ति एव अनुवृत्ति। तर्हि प्रत्यय इति प्रथमं। सप्तभेदाः सन्ति। कति कोऽपि वक्तुं शक्नोति वा? कति प्रत्ययाः सन्ति, प्रत्ययभेदाः? सनादि प्रत्ययः, कृदन्तः, स्त्री प्रत्ययः, हा, स्त्री प्रत्ययः, हा, तद्धित् प्रत्यय, तद्धित्
दर्शयामि एव अस्तु तर्हि किमस्ति प्रथमं सनादिप्रत्ययः तेन किं भवति तैः किं भवति नूतनस्य धातोः एव निर्माणं भवति दया मूलधातवः 2000 सन्ति मूलधातु महोदय नमस्ते महोदय क्षम्यताम् अहमस्मि अत्र अस्ति वा पञ्चनिमेषे अस्तु केवलम् एतत् प्रारम्भं न करोमि चिन्ता मास्तु समापयतु तर्हि प्रथमं सनादिप्रत्ययः किं कुर्वन्ति प्रथमं तत्र 2000 धातवः सन्ति ते औपदेशिकधातवः अनन्तरं सनादिप्रत्ययानां योजनेन ये नूतनाः धातवः भवन्ति ते आतिदेशिकधातवः इति वदन्ति उच्यन्ते तर्हि सनादिप्रत्ययः तत्र उदाहरणं कोऽपि वक्तुं शक्नोति वा कति वयं जानीमः एकं तु वयं द्वयस्य अस्माभिः अध्ययनं कृतमस्ति GP 1 सन् प्रत्ययः न सन् इति प्रत्ययः द्वितीयः प्रत्ययः सन् प्रत्ययः सन् एकः द्वितीयः सन् सनादिप्रत्ययेषु 12 प्रत्ययाः सन्ति नीच प्रत्यय नीच् प्रत्ययः सन् तथा नीच् इति द्वयस्य अध्ययनम् अस्माभिः कृतमस्ति विकरणप्रत्ययः 20 तत्र धातोः तिङन्तानां निर्माणं कर्तुं तत्र प्रथमं तु मूलधातुः अस्ति अनन्तरं धातुभ्यः विकरणप्रत्ययाः सन्ति अनन्तरमेव तिङ्प्रत्ययः आगच्छति तर्हि तत्र गणव्यवस्था अस्ति तर्हि तादृशः 20 प्रत्ययाः सन्ति ते विकरणप्रत्ययाः अनन्तरं तिङ्प्रत्ययः सर्वे जानन्ति तेन लकाराणां निर्माणं भवति अनन्तरमस्ति कृत् प्रत्ययः तर्हि प्रायशः इति प्रायशः एव वक्तुं शक्नुमः केचन जनाः तस्य कृत् प्रत्ययेषु केषाञ्चन प्रत्ययानामपि योजनां कुर्वन्ति अतः 140 इति प्रायशः कृत् प्रत्ययः तर्हि कृत् प्रत्ययः धातुभ्यः एव भवन्ति अनन्तरं किं भवति तेषां नामपदस्य निर्माणम् एव भवति नामपदस्य निर्माणं कर्तुं कृत् प्रत्ययः भवन्ति अनन्तरं सुप्रत्ययात् वयं जानीमः विभक्तिप्रत्ययः स्त्रीप्रत्ययः तथा तद्धितप्रत्ययः सुबन्तेभ्यः भवन्ति न तु धातुभ्यः इति केवलं पुनस्मरणं कृत्वा अनन्तरं कृदन्त इत्युक्ते किम् इति अहं किञ्चित् उक्तवान् कृदन्त धातुः अधिक कृत् प्रत्ययः कृत् अन्ते अस्ति तत् कृदन्त तर्हि कृदन्त इत्युक्ते कृत् प्रत्ययस्य म्यूट् मध्ये भगिनी सर्वं महाराष्ट्रः शृणोति हरि ओम् हरि ओम् भगिनी म्यूट् मध्ये गच्छतु वैदेही भगिनी अखिल महाराष्ट्रः शृणोति क्षम्यताम् अस्तु तर्हि कृदन्त 2000 औपदेशिकधातवः अनन्तरम् अतिदेशिकधातवः तु अनन्ताः तत्र लिमिट् एव नास्ति पाणिनिना अस्माकं कृते स्वातन्त्र्यं दत्तमस्ति तर्हि कृतप्रत्ययः 40,100 सन्ति सर्वाणि कृदन्तानि प्रथमं तु प्रातिपदिकसंज्ञकाः एव भवन्ति प्रातिपदिकसंज्ञकानि सन्ति पदानि सर्वे कृतप्रत्ययाः सर्वेभ्यः धातुभ्यः सर्वासु अवस्थासु वा न विधीयन्ते एतदपि महत्त्वपूर्णमस्ति अस्माकं कार्यं सुलभं किमर्थं न भवति तत्र कः प्रत्ययः कुत्र गच्छति किमपि एतत् सर्वं तदर्थमेव बहूनि सूत्राणि तत्र सन्ति अतः अस्माकं कार्यं क्लिष्टं किमर्थं भवति किमस्ति एतत् तत्र सूत्राणि सन्ति एतस्य योजना करणीया एतस्य प्रत्ययस्य वा एतस्य प्रत्ययस्य कुत्र योजना करणीया कुत्र न करणीया तदर्थं प्रक्रिया अपि कीदृशी करणीया एतस्य कृते बहूनि सूत्राणि सन्ति अतः
तस्य यदि अत्यावश्यकता नास्ति शिष्टप्रयोगं दृष्ट्वा वयं तस्य उपयोगं कर्तुं शक्नुमः। अन्यथा एतत्तु एकजन्मापि पर्याप्तं न भवति। एकं जन्म तर्हि अष्टाध्याय्यां 3.1.91 इत्यतः पश्यन्तु कति सूत्राणि सन्ति। 3.4.76 इति यावत्सु सूत्रेषु कृत् प्रत्ययाधिकाराः सन्ति। प्रत्ययाधिकारः कृत् इति 3.1.91 ततः आरभ्य कृत् प्रत्ययानां योजना भवति। अत्र वयं किञ्चित् स्थगयामः। अद्य अनन्तरम् अग्रे गच्छामः। प्रथम अध्यायस्य निरूपणार्थम् अद्य अस्मासु उपस्थितः अस्ति दयानन्द पै महोदयः। दयानन्द पै महोदयः अस्माकं प्रशिक्षितः शिक्षकः अस्ति, सेवानिवृत्तः, वित्तकोशतः सेवानिवृत्तः अस्ति। इदानीं संस्कृतभारत्याः कार्यं करोति सम्यक् रीत्या पूर्णतया। तर्हि महोदयः प्रशिक्षितः अपि अस्ति। महोदयं प्रार्थये किञ्चित् प्रथम अध्यायस्य विषये निरूपणं कुर्यात्। महोदय। आमां नमस्ते महोदय। नमस्ते। सर्वेभ्यः नमस्कारः। नमो नमः। नमो नमः सर्वेभ्यः नमो नमः। अहं शिक्षकः अस्मि, प्रशिक्षितः अस्मि, सर्वम् अस्मि, परन्तु अहमपि छात्रः एव किञ्चित् अग्रे अस्मि तावदेव। अहमपि संस्कृतस्य तथा गीतायाः अभ्यासं कुर्वन् अस्मि। यथा महोदयेन उक्तम् आसीत् कि प्रथमाध्यायस्य निरूपणम् अत्र करणीयम् इति, यथामति अहं किञ्चित् मम निरूपणं, मम अवगमनं यथा अस्ति तस्य निरूपणम् अत्र कर्तुं किञ्चित् प्रयत्नं करोमि। अध्यायस्य पाठनं जातम् अस्ति इति अहं मन्ये। हरि ओम्। सर्वे वीडियो उद्घाटयन्तु कृपया। सर्वे कृपया वीडियो उद्घाटयन्तु। सर्वे प्रथमाध्यायस्य अभ्यासं कृतवन्तः। यदा वयं तस्य अभ्यासं कुर्मः, कुत्रापि अस्माकं किमपि प्रश्नाः भवन्ति, तत्र कुत्रापि एकः शब्दः, एकः पदं भवति, तस्य किञ्चित् मम पिन् करोति वा महोदय? हरि ओम्। पिन् अस्ति महोदय। पिन् अस्ति खलु? अस्तु। दृश्यते वा? एकनिमिषम् न स्यात्। इदानीं सर्वेषां कृते करोमि। अभवत् वा? अस्तु, चिन्ता मास्तु, नास्ति। अभवत् न? इदानीम् अस्ति। अस्ति किल? न दृश्यते वा? दृश्यते। मम सङ्गणके तु अस्ति एव, पिन् एव अस्ति। सर्वेषां कृते न भवति वा? सर्वेषां कृते एव अस्ति पिन्। अस्तु। पुनः अस्तु, मया कृतमस्ति, चिन्ता मास्तु। दृश्यते वा? हरि ओम्। अस्तु। तदा वयं तस्य शब्दस्य विषये, तस्य पदस्य विषये किञ्चित् अधिकं चिन्तनं कुर्मः चेत् किञ्चित् अधिकस्य विषयस्य उद्घाटनं भवति। तदा तस्य भाववृद्धिः भवति। तदेव कृत्वा अहं किञ्चित् अत्र वदामि। अस्तु। प्रथमाध्यायस्य निरूपणं। प्रथमाध्याये किमस्ति? प्रथमाध्याये महाभारतस्य युद्धस्य आरम्भः, तदेव तत्र उक्तम् अस्ति। इदानीं परिस्थितिः का? उभयौ सैन्यौ रणाङ्गणे सिद्धौ स्तः, परस्परम् अभिमुखं स्तः। कुत्र युद्धः भवति? धर्मक्षेत्रे कुरुक्षेत्रे इति उक्तमस्ति। कुरुक्षेत्रे किमर्थं? तत्र कुरुमहाराजेन तपम् आचरितमासीत्, अतः तत् कुरुक्षेत्रं। तत्र इदानीं युद्धं भवति। किमर्थं युद्धं? धर्मनिर्णयार्थं युद्धं भवति।
अतः क्षेत्रं धर्मक्षेत्रम् अपि युद्धम् अपि धर्म्यम्। अत्र युद्धस्य श्रावणार्थं धृतराष्ट्रस्य कृते व्यवस्था कृता आसीत् व्यास ऋषिणा। सञ्जयः अस्ति तत्र निरूपणं कर्तुं। धृतराष्ट्रः पृच्छति, किं पृच्छति? जानीमः धर्मक्षेत्रे कुरुक्षेत्रे मामकाः पाण्डवाः किं कुर्वन्ति इति। मामकाः किमर्थं? तत् शब्दः पदं किं सूचयति? धृतराष्ट्रस्य मनस्थितिं सूचयति। कथं? किञ्चित् पृष्ठभागं गच्छामः। सर्वे जानन्ति धृतराष्ट्रः अन्धः, राजा भवितुं नार्हः। अतः पाण्डुराजेन राज्यभारं कृतमासीत्। इदानीं तस्य पुत्रः युधिष्ठिरः महाराजः भवेत् इति धर्ममार्गः अस्ति। सर्वेषां किं तत्र अनुमतिः मया आसीत्। तेन प्रकारेण तस्य युवराजपट्टाभिषेकः अपि जातमासीत्। परन्तु धृतराष्ट्रस्य मनसि किम्? अहमेव ज्येष्ठः, अत्र सिंहासनस्य उपरि मम एव अधिकारः अस्ति खलु। अहमेव राजा अस्मि। मम पुत्रः एव अग्रे राजा भवेत्, दुर्योधनः एव राजा भवेत् इति तस्य मनसि। किन्तु प्रत्यक्षेन सः वक्तुं न शक्तवान् आसीत्। सर्वे ज्येष्ठाः श्रेष्ठाः ये सन्ति तेन सर्वेण अनुमतिं दत्तमासीत् युधिष्ठिरस्य राज्याभिषेकस्य कृते। अनन्तरं दुर्योधनः तु धृतराष्ट्रस्य पुत्रः एव। सः पाण्डवान् हस्तिनापुरे न इष्टवान् आसीत्। सः बहवः कुकृत्यान् कृतवन्तः। एकवारं स्मरन्तु, ये सर्वे महाभारतं जानन्ति। बाल्यकाले भीमसेनस्य विषप्राशनप्रयोगः अपि आसीत्। सर्वे जानन्ति किल? हरि ओम्। हरि ओम्। आं महोदय। कथा जानन्ति सर्वे। अग्रे किं लाक्षाग्रह प्रकरणमासीत्। तेषां दहनं कर्तुमपि प्रयत्नमासीत्। अनन्तरं तेषाम् अरण्यवासः। अनन्तरं ये प्रत्यागतवन्तः द्रौपद्या सह, तदा तस्य युवराजपट्टाभिषेकः जातमस्ति। अनन्तरं तेषाम् इन्द्रप्रस्थ अस्ति किल? इन्द्रप्रस्थं प्रेषणमासीत्। इन्द्रप्रस्थ न किमस्ति? इन्द्रप्रस्थ एव। इन्द्रप्रस्थस्य प्रेषणमपि आसीत्। अनन्तरं छलद्यूतः अपि आसीत्। अनन्तरं द्रौपद्या सह दुर्व्यवहारः अपि आसीत्। अत्र सर्वत्र धृतराष्ट्रेण किञ्चित् धनात्मकरीत्या व्यवहारः न आसीत्। सः कुत्रापि दुर्योधनस्य खण्डनं न कृतवान्, तस्य दण्डनमपि न कृतवान्। तत्र सः हस्तक्षेपं कृतम् आसीत् चेत् वरमासीत्, त्वदर्थः न कृतवान्। तदा किम् अभवत्? सः वदति किम् कि धृतराष्ट्रः मम न शृणोति, सः दुष्टः अस्ति, पाण्डवाः सर्वे मम पुत्राः एव। तथैव सः वदति, परन्तु मनसि अन्यत् एव आसीत्। सः दुर्योधनस्य पक्षपाती एव आसीत्। दुर्योधनस्य एव अग्रे राज्यभारः भवेत् इति तस्य मनसि आसीत्। अग्रे इदानीं युद्धं यदा भवति तस्य कारणं किम् इति पश्यामः चेत् द्यूतस्य नियमानुसारम् इन्द्रप्रस्थम् अन्यत् सर्वं
पाण्डवानाम् अधिकारं यथा अस्ति तत्सर्वं प्रतिदातव्यम् आसीत्, परन्तु दुर्योधनः न प्रतिदातुं न इच्छति। स वदति अहं न ददामि, ते इच्छन्ति चेत् युद्धं कुर्वन्तु इति स उक्तवान्, अतः एव युद्धः अत्र। तत्रापि धृतराष्ट्रः किमपि न उक्तवान्। स यदा उक्तमासीत् यत् तेषां किमपि अस्ति ददातु, युद्धं न भवेत् इति स उक्तवान् आसीत्, युद्धः एव न अभविष्यत्, परन्तु तेन न उक्तम्। अप्रत्यक्ष एतत् सर्वं भवेत् इति तस्य मनसि आसीत्, अतः एव एतस्य किं युद्धस्य कृते धृतराष्ट्रः एव कारणम् इति मम मतम्। तदेव तस्य मनसि आसीत्, तदेव अत्र मामकाः इति तस्य मनसः आगतः अस्ति। अत्र किं वदति, मामकाः पाण्डवाः इत्युक्ते दुर्योधनादयः मामकाः, पाण्डवाः पाण्डवाः एव। प्रत्यक्षेण से उक्तमासीत् पाण्डवाः सर्वे मम पुत्राः एव, एवं न। अत्र स्पष्टतया दृश्यते अस्माकं धृतराष्ट्रस्य मनस्थितिः कीदृशी आसीत् इति। अग्रे गच्छामः। तस्य प्रश्नद्वयम् अस्ति किल। प्रथमः अस्ति मामकाः किं कुर्वन्ति, अनन्तरं पाण्डवाः किं कुर्वन्ति। प्रथमं सञ्जय वदति मामकाः किं कुर्वन्ति, दुर्योधनादयः किं कुर्वन्ति, तस्य उत्तरं ददाति। किञ्चित् क्षम्यताम्। अस्तु, अत्र अस्ति दुर्योधनस्य सेनावलोकनम्। दुर्योधनः किं करोति, पाण्डवानां सैन्यं पश्यति। तेन किं दृष्टं, तत्र सम्यक् रीत्या व्यूढः सेना, पाण्डवानां सेना, तस्य सेनस्य व्यूहरचना कौशल्यं सः पश्यति। तदा तस्य मनसि झटति द्रोणस्य नाम आगच्छति। किमर्थं, पाण्डवानां सेनापतिः कः जानाति वा कोऽपि? दृष्टद्युम्नः। दृष्टद्युम्नः एव। द्रुपदपुत्रः न? दृष्टद्युम्नः द्रुपदपुत्रः एव अस्ति। शृणोतु, दृष्टद्युम्नः द्रोणेन पाठितः, द्रोणस्य शिष्यः सः। सः अस्ति द्रुपदस्य पुत्रः। द्रुपदः कः? द्रुपदः अस्माकं द्रोणस्य मित्रं वा शत्रु? मित्रम् आसीत्। अनन्तरं शत्रुत्वं, तत्र शत्रुत्वमेव अस्ति किल। अतः यदा शत्रु अस्ति, शत्रोः पुत्रस्य पाठनम् आसीत्। दुर्योधनः किं चिन्तयति, स चिन्तयति एतत् मूर्खतनमेव। किमर्थं पाठितं, सः एव अत्र युद्धं करोति। अतः अन्यविषये किमस्ति, अत्र पाञ्चालाः पूर्वतनकालतः किं कुरुक्षेत्रस्य, कुरुवंशस्य, हस्तिनापुरस्य शत्रवः एव। अतः शत्रुराजपुत्रस्य पाठनं करोति एषः कृतवान्, एषः तदपि राजद्रोहः एव इति तस्य मनसि। परन्तु द्रोणः तस्मिन् काले एकः श्रेष्ठः आचार्यः आसीत्। समाजे तस्य गौरवम् अपि तादृशः आसीत्। तदा कोऽपि तं प्रश्नं न कृतवन्तः। स पाठितवान्। तस्य नीतिः किमासीत्, क्षत्रियान् एव पाठयामि, अन्यं न। अतः सः तस्य नीत्यानुसारं पाठितमासीत् तेन। परन्तु दुर्योधनः चिन्तयति तत् राजद्रोहः एव। इदानीं ते सर्वे तस्य कौशलम् उपयोगं कृत्वा तस्य किं तं प्रति एव युद्धं कुर्वन्ति। अतः सर्व किञ्चित् द्रोणं श्रावयितुं सः तत्र गच्छति। अतः तत्र गत्र वदति, किं वदति तत्र,
पश्यतु भवतः एव सर्वे शिष्याः पश्यतु तेषां युद्धकौशल्यं भवान् एव पाठितवान् खलु इदानीं ते सर्व आगत्य भवन्तं प्रति एव युद्धं कुर्वन्ति किं तदा ते आगत्य नमस्कारं वा पादस्पर्शं वा न कुर्वन्ति खलु अत्र एकं मारयति युद्धमेव करोति तदा किं सम्यक् रीत्या युद्धं करोति वा न करोति इति तस्य सन्देहः प्रियपाण्डवाः सर्वे सन्ति प्रियशिष्याः सर्वे सन्ति अतः तं प्रति युद्धं द्रोणः सम्यक् रीत्या करोति वा न करोति मम विजयस्य कृते सः सम्यक् रीतिं युद्धं करोति वा न करोति इत्येव तस्य सन्देहः अतः सः वदति एवं एते सर्वे अस्ति सम्यक् रीत्या युद्धं करोतु इति अग्रे अपि सः किं वदति इत्यपि पश्यतु यदा सः पाण्डवानां सैन्ये के सन्ति अस्माकं सैन्ये के सन्ति एतत् सर्वं यदा सः वदति अग्रे सः किञ्चित् योजयति पश्यतु किं मम सैन्ये किमस्ति अग्रे सः वदति अपर्याप्तं सैन्यम् अस्ति अत्र अपर्याप्तम् इत्यस्य अत्र किम् अनलिमिटेड इति अर्थः अपरिमितम् इत्यपि तस्य अर्थः भवति मम समीपे अपरिमितं सैन्यम् अस्ति पाण्डवानां समीपे पर्याप्तम् इत्युक्ते लिमिटेड इति अस्ति अपि तस्य अर्थः भवति मम समीपे अपरिमितं सैन्यम् अस्ति तत्र पाणी दे ना कुल्ला कर लियो तत्र बहवः शूराः सन्ति ते सर्वे नानाशस्त्र विशारदाः सन्ति ममर्थे त्यक्तजीविताः अपि सन्ति किमर्थम् एतत् सः वदति किञ्चित् तत्र चिन्तनं भवेत् सः तस्य मनसि सन्देहः आसीत् कि दुर्योधनः सम्यक् द्रोणः सम्यक् रीत्या युद्धं करोति वा न करोति इति अतः सः वदति भवान् सम्यक् युद्धं करोति वा न करोति मम विजयस्य कृते युद्धं सम्यक् करोति वा न करोति नो चेत् मम समीपे अपरिमितं सैन्यम् अस्ति तत्र बहवः शूराः सन्ति ते अपि नानाशस्त्राणां किं योजनं कर्तुं शक्नुवन्ति ते विशारद ते अपि विशारदाः सन्ति ते मम कृते त्यक्तजीविताः सन्ति प्राणार्पणं कर्तुम् अपि सिद्धाः सन्ति इत्युक्ते भवान् अस्ति वा 100% युद्धं कर्तुं भवान् सिद्धः अस्ति वा ते सर्वे सन्ति भवान् अस्ति वा नो चेत् गच्छतु भीष्मस्य रक्षणं करोतु इति वदति तत् किं दर्शयति एकमस्ति दुर्योधनस्य अहङ्कारः तस्य किम् आत्मविश्वासः न वदामः किञ्चित् अग्रिम भावः अस्ति तत्र अनन्तरं ज्येष्ठानां प्रति अगौरवः अत्र किं वदति भवान् सम्यक् युद्धं न करोति गत्वा भीष्मस्य रक्षणं करोतु अन्ये सर्वे युद्धं कुर्वन्ति मम विजयं ते सर्वे आनेतुं समर्थाः सन्ति इत्यस्ति तस्य अर्थः अस्तु किञ्चित् अग्रे गच्छामः भीष्ममहाशयः सः किं करोति तस् सिंहनादं करोति शङ्खं दमति किमर्थं दमति युद्धस्य आरम्भः भवेत् इति सूचना अस्ति तत् युद्धस्य आरम्भं करोतु इति परन्तु सञ्जयः किं वदति तस्य सञ्जनयन् हर्षं क्रुरद्ध पितामहः दुर्योधनस्य हर्षस्य वर्धनार्थं शङ्खवादनम् आसीत् वा मम प्रश्नः नास्ति एव तत्र सूचना आसीत् सैनिकानां कृते कि युद्धस्य आरम्भं करोतु आक्रमणं करोतु इति परन्तु दुर्योधनस्य
सन्तोषः किमर्थम् इति वयं चिन्तयामः चेत् पश्यन्तु, युद्धं भवेत्, युद्धस्य इच्छा दुर्योधनस्य एव आसीत्। अन्ये सर्वे उक्तवन्तः युद्धं न भवेत्, पाण्डवानां यत्किमपि अस्ति तद् ददातु, युद्धः न भवेत्, युद्धं हानिकारकमस्ति इति सर्वे उक्तवन्तः। परन्तु सः न श्रुतवान्, सः एव उक्तवान् युद्धम् एव भवेत् इति। इदानीं तस्य इच्छायाः किं सम्पूर्णं भवन् अस्ति। तस्य इच्छस्य परिपूर्णतां गमनम् आसीत्। अत्र शङ्खध्वनि श्रुत्वा तस्य सन्तोषः, अत्र सन्तोषः किमर्थम् आसीत्? मम इच्छा इदानीं पूर्णं गच्छन् अस्ति, अतः एव तस्य सन्तोषः, अन्यत् किमपि नास्ति। तस्य सन्तोषः प्रासङ्गिक एव, भीष्मेन उद्दिष्टं नासीत् इति तत्र स्पष्टतया दृश्यते। अग्रे पश्यामः, यदा सः ध्वनिं करोति, शङ्खध्वनिं करोति, यदा सः सूचना ददाति सर्वे युद्धं कुर्वन्तु इति, तदा दुर्योधनस्य सैन्ये ये सैनिकाः आसन् तेषां येषां सर्वे हस्ते यानि कानि रणवाद्यानि आसन् तान् सर्वान् ते किं वादितवन्तः, सहसा वादितवन्तः। तदा किम् अभवत्? एकस्मिन् काले सर्वे वाद्यानां वादनेन किं भवति? तत्र किमपि अन्वय नास्ति, ध्वने किमपि क्रमः नास्ति, अतः कोलाहलः एव, किञ्चित् तुमुलः एव जातः इति। तस्य अन्य किमपि न अभवत्, केवलं तुमुलम् एव। एतदस्ति मामकाः किं कुर्वन्ति रणराङ्गने, दुर्योधनादयः किं कुर्वन्ति इति दुर्योधनस्य सेनावलोकनम्। अनन्तरम् इदं वदति, उत्तरं ददाति द्वितीयः प्रश्नस्य, पाण्डवाः किं कुर्वन्ति? सः अर्जुनस्य प्रवेशम् एव कीदृशवर्णनं, तस्य वर्णनं कीदृशम् अस्ति तस्य पश्यतु। श्वेताः हयः, महान् रथः, तस्मिन् स्थितौ कृष्णार्जुनौ, दिव्यौ शङ्कौ प्रदद्मतुः। कीदृशं विवरणम् अस्ति पश्यतु। एतस्य प्रभावः पाण्डवानां सेनायाम् उपरि कीदृशः भवेत्? श्वेताः महान् रथः, स वदति महान् रथः, तादृशरथः अत्र कुत्रापि नास्ति, महान् रथः। तत्र कृष्णार्जुनौ, भवान् सर्वे जानन्ति कृष्णः अपि एकः महारथः। एकस्मिन् रथे महारथौ द्वौ, कुत्रापि अस्ति वा अत्र? न, तदेव तत्र विशेषता अस्ति। कृष्णस्य सारथ्यम् आसीत् अर्जुनस्य कृते। तस्य प्रभावः कीदृशः भवितुमर्हति? अस्माकं सैन्यस्य मुख्यः अर्जुनस्य सारथ्यं कृष्णः एव करोति, तदा पाण्डवानां सेनायाः आत्मविश्वासस्य वर्धनमेव भवति। अग्रे सः दिव्यौ शङ्खौ इति वदति। कृष्णस्य पाञ्चजन्यं अस्माकम् अर्जुनस्य देवदत्तः किं वदति? दिव्यौ। किमर्थं दिव्यौ? यत् दिव्यम् अस्ति तस्य परिणामः अपि दिव्यः एव भवति खलु। अतः तस्य ध्वनिः यत् आसीत् तस्य प्रभावः अलौकिकप्रभावः आसीत्। पाण्डवानां सेनायाः उपरि अलौकिकप्रभावः आसीत्, अतः ते शङ्खः किं दिव्यः इति। अतः
अत्र शङ्खध्वनिः किमासीत्? यदा कौरवानां सेनायां शङ्खध्वनिः यदा आसीत् तदा तुमुलः एव जातः, अन्यत् किमपि नास्ति। अत्र दिव्यस्य शङ्खस्य वादनेन अलौकिकप्रभावः पाण्डवानां सेनायाम् उपरि, अतः पाण्डवानां सेनायाम् आत्मविश्वासस्य वर्धनम् आसीत् इति तस्य अर्थः। अग्रे पश्यामः। अनन्तरं यदा एतेषां एतयोः शङ्खध्वनिः जातमस्ति, अनन्तरं पाण्डवानां सेनायां ये महारथाः आसन् ते सर्वे तेषां शङ्खान् दमन्ति। कथं? पृथक् पृथक् इत्युक्ते किं? क्रमेण वदन्ति। तत्र किमपि क्रमः आसीत्। इत्युक्ते किम्? अत्र यदा तेषां वादनम् अभवत् तत्र तुमुलः एव, अन्यत् किमपि नास्ति, तत्र क्रमः नासीत्। अत्र शङ्खध्वनेः क्रमः आसीत्। इत्युक्ते अत्र पाण्डवानां सेनायां किञ्चित् अनुशासनम् अस्ति, क्रमः अस्ति, अनुशासनम् अस्ति। तत् अनुशासनं तत्र नासीत्। तथैव अस्माकं दुर्योधनादयः भीताः। हृदयं व्यधार किमस्ति? वदति कोऽपि? किमस्ति तत्र? नभश्च पृथ्वी किं? तुमुलं व्यनुदारयन्। तत्र असमति दुर्योधनादयः भीतः इति स वदति। एकस्मात् ध्वनिना किं ध्वनेः, एकस्मात् ध्वनेः दुर्योधनादयः भीताः भवितुम् अर्हन्ति वा? तेऽपि शूराः, धीराः, वीराः, महारथाः। तत्र तेषां भीतिः किमर्थमासीत्? अस्माकं सेनायाम् अनुशासनं नास्ति, तेषां सेनायाम् अनुशासनम् अस्ति। यदा वयं दृष्टवन्तः तत्र किम् अभवत्? दुर्योधनस्य किञ्चित् कलह द्रोणेन सह, अनन्तरं कोलाहलः, एतदेव आसीत् खलु तत्र। तत्र अनुशासनं नास्ति, अत्र अनुशासनम् आसीत्। एषः विषयः किञ्चित् भयङ्करः अस्माकं दुर्योधनादयान् कृते। एतस्य अर्थं वयं तत्र ज्ञातुं शक्नुमः। अग्रे गच्छामः। समयः अस्ति खलु महोदय? किञ्चित् हरि ओम्। अस्ति अस्ति। अग्रे अर्जुनः सिद्धः भवति। अत्र सर्वे सिद्धाः सन्ति। इदानीं युद्धं कुर्मः। शङ्खध्वनिः अपि अभवत्। सैन्ये सर्वे शस्त्रास्त्र चालनम् आरम्भं कृतवन्तः। शस्त्रसम्पाते सर्वे कृतवन्तः। अहमपि युद्धस्य आरम्भं करोमि इति मत्वा अर्जुनः शस्त्रास्त्रं स्वीकुर्वन् कृष्णं वदति। किं वदति? मम रथं किञ्चित् नीत्वा उभयोः सेनयोः मध्ये स्थापयतु। अहं किञ्चित् द्रष्टुमिच्छामि अत्र के सन्ति, अहं युद्ध कुत्र करोमि, कै सह करोमि, एतत् सर्वं वयं किञ्चित् द्रष्टुमिच्छामि, किञ्चित् रथं नीत्वा तत्र स्थापयतु इति वदति। सः अपि तत्र नीत्वा रथं स्थापयति। तदा तेन यत् दृष्टं तेन अर्जुनः भीतः इति वक्ति। एकस्मिन् रणाङ्गणे अर्जुनसदृशः वीरः भीतः भवितुं शक्यते वा? नैव एव। अग्रे अपि पश्यतु, तस्य सिद्धता कीदृशी आसीत् युद्धस्य कृते।
तस्य महारथः यत् अस्ति केन दत्तमासीत् जानाति वा? केन दत्तः आसीत्? खाण्डववन दहन प्रकरणे अग्निना दत्तमासीत्। तत् तस्य गाण्डीवः तुणीरापि सः दिव्यास्त्राणि इन्द्रतः प्राप्तानि आसीत्। अनन्तरं पाशुपतास्त्रं सः स्वीकृतमासीत् साक्षात् परमेश्वरतः अस्ति किल। अनन्तरं आम् हनुमान् कुत्र अस्ति? तस्य रथस्य केतने स्थितः अस्ति, जानाति खलु? किमर्थं तत्र अस्ति सः? रथस्य रक्षणार्थम् अस्ति। कपिध्वज कपिध्वजः। अनन्तरं श्रीकृष्णस्य सारथ्यम्। अत्र तस्य पुरतः को वा युद्धं कर्तुं शक्नोति? एतत्सदृशः तस्य सिद्धता यदा अस्ति, परन्तु तत्र गत्वा सः भीतः। किमर्थं? तस्य सिद्धता आसीत् शत्रोः पुरतः युद्धं कर्तुं, परन्तु अत्र के सन्ति? सर्वे बान्धवाः सन्ति। उभयौ सेनौ अपि बान्धवाः एव। यदा ते एव परस्परं युध्यन्ते, ते एव परस्परं मारयन्ति, ते एव म्रियन्ते। अत्र ये बान्धवाः मम सन्ति, एतस्मिन् युद्धे बहवः म्रियन्ते। एतादृशः ज्ञानोदयः इदानीमेव आसीत् तत्र। तत्काले अकस्मात् तस्य विषये कदापि न तेन चिन्तितमासीत्। एतः युद्धं करणीयम् इत्येव तस्य मनसि आसीत्। युद्धस्य परिणामः किं भवति तस्य विषये सः कदापि न चिन्तितवान् आसीत्। इदानीम् एव अकस्मात् तस्य पुरतः चित्रम् आगतं यत्र मम सर्वे बहवः बान्धवाः, सर्वे नास्ति चेत् बहवः बान्धवाः अत्र म्रियन्ते। कस्यचित् एकस्य मरणं भवत्यपि तस्य परिस्थितिः कीदृशी भवति जानीमः वयं सर्वे। परन्तु यत्र सर्वे बान्धवाः एतस्मिन् युद्धे म्रियन्ते इति तस्य साक्षात्कारः भवति, तत्र किं भवति? आघातः एव। तस्य मनसः उपरि आघातः एव आसीत्। अतः सः भीतः। किं वदति? मम शरीरे कम्पनम् अस्ति, सर्वत्र किं बलहीनता अस्ति, अहं किं शस्त्रास्त्रं धर्तुं न शक्नोमि, अत्र अहं स्थातुमपि न शक्नोमि, अतः एतत् युद्धं न भवेत्, अहं युद्धं न करोमि इति सः कृष्णं वदति। बान्धवानां पुरतः अहं युद्धं न करोमि, बान्धवान् अहं न मारितुं न शक्नोमि, अतः अहम् एतत् युद्धं न करोमि। एतेन युद्धेन किं भवति? मम विजयं भवेत्, तदनन्तरं राज्यमपि भवेत्, अनन्तरं तत्र सुखमपि भवेत्। परन्तु एतान् बान्धवान् मारित्वा तत् विजयं भवति चेत् अहं तत् विजयं न इच्छामि। तादृशेन विजयेन यदि अहं मम राज्यं प्राप्नोमि चेत् अहं तत् राज्यं न इच्छामि। तस्मिन् राज्ये ये बान्धवाः न भवन्ति, तत्र सुखम् अहं कथम् अनुभवितुं शक्नोमि? तस्य सुखस्य कः अर्थः? अतः तस्य सुखस्य अपि न
मम इच्छा नास्ति, तस्य राज्यस्य अपि इच्छा नास्ति, तस्य विजयस्य अपि नास्ति, अनन्तरं यद् युद्धम् अपि कर्तुं न इच्छामि, स्पष्टतया सः वदति। अहम् एतेषां बन्धूनां मारणं न कर्तुं शक्नोमि, तस्य उत्तरः। अग्रे सः वदति, एतेषां मारणेन किं भवति पश्यतु, का प्रीतिः स्यात् जनार्दन, एतान् सर्वं मार्तुं कीदृश प्रीतिः भवति, अस्माकं कीदृश सुखं भवति। एतान् प्रीतिन सुखं कीदृशं सुखं भवति। अत्र सुखं न, वयं पापम् एव संग्रहणं कुर्मः, तत्र पापस्य संग्रहणम् एव भवति। पुण्यं न भवति, सुखं न भवति, किमपि न भवति, अत्र पापसंग्रहणम् एव भवति। अग्रेपि सः किं वदति, अत्र वंशनाशः भवति, मित्रद्रोहः भवति। वंशनाशः तु वयं जानीमः, अत्र सर्वे बान्धवाः सर्वे अस्ति, सर्वे क्षत्रियः सर्वे तत्र सन्ति, तेषां वंशस्य नाशः भवति, तेषाम् अन्यत्र सर्वत्र स्वतः कुरुवंशस्य नाशः अपि भवति, अन्येषां किं क्षत्रियाः सन्ति तेषां वंशस्य अपि नाशः भवति। तद्भवति। मित्रद्रोहः किमर्थम्, अत्रे बहवः मित्राणि अपि, बहूनि मित्राणि अपि सन्ति, तेषां सह अर्जुनस्य सहवासः आसीत् खलु, तेन सह तस्य भोजनम् आसीत्, व्यवहारः आसीत्, विहारः आसीत्, सर्वे इदानीमेव सर्वे परस्परं युद्धं कुर्वन्ति, शस्त्रास्त्रं स्वीकृत्य युद्धं कर्तुम् अत्र सन्ति, ते सर्वे आदौ मित्राणि एव आसन्। तदा मित्रद्रोहः एव भवति। मया युद्धस्य विजयार्थम् अहं मित्राणां बलिः ददामि। इदानीं तेषां बलिः इत्युक्ते किं, मित्रद्रोहः एव। तस्य मैत्रेः वयं मैत्रीं कुर्मः, दुरुपयोगम् एव कुर्मः, अतः मित्रद्रोहम् अस्ति इत्यपि सः वदति। अग्रे किं वदति, मित्रद्रोहः वा वंशनाशः वा एते धार्तराष्ट्राः ये सन्ति, दुर्योधनादयः, तत्सर्वं द्रष्टुं न शक्नुवन्ति। किमर्थं, तेषां दृष्टिः एव नास्ति, प्रहतचेतसः अंतःकरणं नास्ति, अंतःकरणे तादृश दृष्टिः एव नास्ति तेषां मनसि, अतः ते एतत् सर्वं द्रष्टुं न शक्नुवन्ति। अत्र वंशनाशः भवति, मित्रद्रोहः भवति, एतत् सर्वं ते दृष्टुं, तेषाम् उद्देशं किं, सिंहासनस्य प्रापनं, राज्यप्रापनं, सिंहासनस्य उपरि उपवेशनं, तदेव तेषाम् उद्देशः अस्ति। तस्य कारणेन तेषां दृष्टिदोषः, ते एतत् सर्वं द्रष्टुं न शक्नुवन्ति। परन्तु वयं सर्वे सज्जनाः, वयं किमर्थम् एतत् सर्वं न दृष्टवन्तः, युद्धस्य निर्णयस्य आदौ वयं किमर्थम् एतत् सर्वं न दृष्टवन्तः। अत्र वंशनाशः भवति, अर्थात् मित्रद्रोहः भवति, एतत् सर्वं न किमर्थं न दृष्टवन्तः, अस्माकम् एव तत्र दोषः अस्ति। एतत् सर्वं द्रष्टव्यम् आसीत्, अनन्तरम् एव निर्णयं स्वीकर्तव्यम् आसीत्। इदानीं तत् न अभवत्, दोषः अस्माकम् एव, अतः अत्र एतत् सर्वं न भवेत्, अतः युद्धं न भवेत्। अतः तस्य तार्किकरीत्या सः वदति, तस्य मनसि यत् स्पष्टतया दृश्यते तदेव सः वदति। अनन्तरं वंशनाशः, युद्धात् परं किं भविष्यति, एकस्य क्षत्रियकुटुम्बस्य कीदृशी परिस्थितिः भवितुम् अर्हति,
एतत् अपि तेन दृष्टमस्ति अत्र। एकस्य कुटुम्बस्य चित्रं वयं द्रष्टुं प्रयत्नं कुर्मः क्षत्रियस्य। युद्धात् परं तत्र ये युवकाः भवन्ति ते सर्वे युद्धे मृताः भवन्ति। गृहे के भवितुम् अर्हन्ति? लघुबालाः, अनन्तरं वृद्धाः, वृद्धमहिलाः, वृद्धाः पुरुषाः, एते सर्वे तत्र भवितुम् अर्हन्ति। तदा ते वृद्धाः सन्ति, ते यावत् पर्यन्तं भविष्यन्ति तावत् पर्यन्तं कुटुम्बस्य धर्मकार्याणि सर्वाणि कुर्वन्ति। तेषां पश्चात् वंशस्य धर्मकार्यं के कुर्वन्ति? तत्र कोऽपि न भवन्ति। अतः वंशस्य धर्मकार्याणि अग्रे न भविष्यन्ति। ये पूर्वकालतः आगतः पुरातन धर्मकार्याणि ते अग्रे न भवन्ति। ते तत्र एव धर्मकार्याणां स्थगनं भवति, अग्रे न गच्छति। तदा किं भवति? अधर्मः एव। अग्रे धर्मकार्याणि न भवन्ति, अस्माकं धर्मः अग्रे न गच्छति, पापस्य विषयः एव। अन्ये अपि पश्यतु, तत्र श्राद्धादिकार्यं कर्तुम् अर्हाः कोऽपि न भवन्ति, श्राद्धादिकार्यः न भवन्ति। तदा पितृलोके ये सन्ति पूर्वजाः, तेषां खेदः, ते नरकमेव प्राप्नुवन्ति। एतत् सर्वं तेन दृष्टमस्ति। अतः सर्वत्र अधर्मः भवति। अन्यत् अपि स वदति, तत्र ये महिलाः भवन्ति, तत्र ये महिलाः भवन्ति, केचन भवन्ति तेषां पतयः युद्धे मृताः, तेषां ग्राहस्थ्यस्य किम्? अनन्तरं युवत्यः भवितुमर्हन्ति, तेषां विवाहस्य किम्? क्षत्रियकुले युवानाम् अभावः भवितुमर्हति, तत्र तेषां विवाहः कैसः? तत्र ब्राह्मणाः सन्ति, शूद्राः सन्ति, वैश्याः सन्ति। तदा एतेषां महिलानां ग्राहस्थ्यम् अन्यवर्णैः सह भवितुम् अर्हति। ते सर्वे धर्मयुक्तजीवनम् एव यापयन्ति इति न शक्नुमः। केचन तत्र दुष्टाः भवन्ति, तेषां सन्तति किं? वर्णसङ्करः एव। तत्र वर्णसङ्करः अपि नरकस्य कारणम्। अतः एतत् सर्वस्य कारणं किं भवति? युद्धम् एव। अतः युद्धात् परं सर्वत्र अधर्मस्य प्रभावः एव भवति। तत्र सर्वस्य अधर्म एव। समाजस्य किं? तुलनायाः किं भवति? नाशः एव भवति। समाजे सर्वत्र अधर्मः एव भवति। एतस्य सर्वस्य कारणम् एतत् युद्धम्। अतः एतत् युद्धम् अहं कर्तुं न इच्छामि। अहम् अत्र एवमेव अत्र स्थिता भविष्यामि, अत्र एव उपविशामि। यद् युद्धे निःशस्त्ररीत्या अहम् अत्र भवामि चेत् ते आगत्य मां मारयन्ति, तदेव वरम्। न्यूनातिन्यूनम् एतस्य सर्वस्य कारणम् अहं तु न भवामि। अतः ते आगत्य मारयन्ति चेत् तदेव वरम् इति उक्त्वा स तत्र एव उपविशति। शस्त्रास्त्रं त्यक्त्वा तत्र एव उपविशति। एतदस्ति पाण्डवाः किं कुर्वन्ति, अर्जुनस्य सेनावलोकनम्। अत्र किञ्चित् वयं तुलना कुर्मः। दुर्योधनस्य सेनावलोकनं,
अर्जुनस्य सेनावलोकनम्। तत्र किमासीत्? दुर्योधनस्य अहङ्कारः, दुर्योधनस्य ज्येष्ठानां विषये अगौरवः। अनन्तरं स किं वदति? एते सर्वे सैनिकाः अत्र सन्ति, ते सर्वे मम कृते किं त्यक्तजीविताः। किमर्थं ते अत्र सन्ति? प्राणार्पणं कर्तुमेव अत्र सन्ति। युद्धः भवति, युद्धे मरणं भवति एव। तत्र विशेषता किम्? युद्धं भवति, मरणं भवति इति मत्वा युद्धं न कुर्मः वा? युद्धं भवति, तत्र मरणम् अपि भवति, राजनः विजयः अपि भवति। राज्ञः विजयस्य कृते सैनिकाः प्राणान् ददन्ति इति सामान्य विषयः एव। तत्र चिन्ता किमर्थम्? एतादृशः मनस्थितिः दुर्योधनस्य आसीत्। एते सर्वे म्रियन्ते, तत्र दुःखं न, एतत् तु सामान्य विषयः एव इति। अर्जुनः किं पश्यति? एते सर्वे बान्धवाः एव सन्ति। अस्माकं सेनायां, तेषां सेनायां ये सन्ति ते सर्वे मम बान्धवाः एव सन्ति। एते सर्वे इदानीं म्रियन्ते अस्माकं युद्धस्य कृते, अस्माकं सुखस्य कृते। एते सर्वे म्रियन्ते, एतेषां हानिः न भवेत् इति तस्य चिन्तनम्। स्पष्टतया किं दर्शति? दुर्योधनादयः लघुचेतसाः, एते सर्वे विशालहृदयाः। किमर्थम्? अर्जुनः सज्जनः, तस्य मनसि, तस्मिन् अंतःकरणे सौजन्यम् अस्ति। अतः एव एतादृशाः विचाराः तत्र भवितुम् अर्हन्ति। तत्र तद् भवितुम् न अर्हति। किमर्थं? प्रहृतचेतसाः, अंतःकरण विहिताः, तत्र ते तादृश भावनाः भवितुं न अर्हन्ति। अतः पाण्डवाः सज्जनाः इति स्पष्टतया दृश्यते। एतदस्ति प्रथमे अध्याये यत् स्पष्टतया दृश्यते। अत्र किञ्चित् न दृश्यते, तत् वयं द्रष्टुं प्रयत्नं कुर्मः वा? अत्र कृष्णः किं करोति? दुर्योधनः कुञ्च करोति, भीष्मः करोति, द्रोणः वदति, सः अस्माकम् अर्जुनस्य विषये अपि वदति। अतः कृष्णः किं करोति? कृष्णः करोति तो एतदेव। अर्जुनः वदति, रथं नीत्वा तत्र स्थापयतु, तत्र नीत्वा स्थापयति। तावदेव तस्य कार्यं वा, अथवा तत्र अन्यत् किमपि अस्ति वा? किञ्चित् वयं पश्यामः। मम दृष्टिः अस्ति तत्र किमपि अन्यत् न। कृष्णः रथं नीत्वा कुत्र स्थापयति? भीष्मद्रोणप्रमुखतः अस्ति किल? हरि ओम्। भीष्मद्रोणप्रमुखतः स्थापयति। किमर्थम्? अन्यत्र कुत्रापि स्थानं नास्ति वा रणाङ्गणे? तत्र एव किमर्थं स्थापयति? प्रथमः प्रश्नः। तत्र स्थापयति। हरि ओम्। प्रमुखतः इत्युक्ते किं? पुरतः, समीपे, पुरतः इति पुरतः। अग्रे तत्र तो स्थापयति तु स्थापयति। सामान्यतः रथिकः यत् वदति सारथी करोति।
तत्रापि अन्यत् किमपि न वदति वदति वा न तस्य कार्यं नास्ति तत् तत्र गत्वा किं करणीयं तत् सा किं रथिका एव चिन्तयति परन्तु अत्र एषः सारथी तत्र रथं स्थापयित्वा किं वदति पश्येतान् समावेतान् कुरून् इति वदति पश्यतु अर्जुनेन उक्तमासीत् तत्र यदा सः उक्तवान् मम रथं नीत्वा तत्र तथा एव तेन उक्तवान् आसीत् तत्र गत्वा अहं किं कर्तुम् इच्छामि तत्र गत्वा अहं द्रष्टुम् इच्छामि अत्र के सन्ति मया सह तत्र के युद्धं कुर्वन्ति मम युद्धं कुत्रं भवति एतत् सर्वम् अहं द्रष्टुम् इच्छामि इति तेन स्पष्टतया उक्तमासीत् तत्र गत्वा सः वदति कुरून् पश्यतु किमर्थं किञ्चित् चिन्तनं कुर्मः चेत् यदा तेन उक्तमासीत् कैमया सह योद्धव्यम् अस्मिन् रणसमुद्यमे एकः अर्थः भवति अत्र के सन्ति तत्र मम युद्धं कुत्र भवति एतदपि एकः भवितुमर्हति अन्यत् कैमया सह योद्धव्यम् एतदपि भवितुमर्हति मया सह युद्धं कर्तुम् अत्र के सन्ति अहं महायोधः मम सिद्धता अपि एवम् अस्ति मया सह अत्र के युद्धं कर्तुं शक्नुवन्ति एतत् अहं द्रष्टुम् इच्छामि अत्र किञ्चित् अहङ्कारः अपि भवितुमर्हति अर्हति वा न तस्य भावः अपि भवितुमर्हति आमाम् किञ्चित् अहङ्कारः क्षत्रियस्य कृते किञ्चित् अहङ्कारः भवेत् एव तत् तस्य किम् अलङ्कारः एव अस्ति तस्य शोभा एव अस्ति परन्तु अत्र तत् किञ्चित् अधिकमासीत् वा तत् कृष्णेन दृष्टमासीत् वा एतस्य किञ्चित् अहङ्कारः अस्ति अत्र एतस्य किञ्चित् सत्यदर्शनं भवेत् इति तेन योजितम् आसीत् वा मनसि चिन्तनम् आसीत् वा तथैव तस्मात् एव अर्जुनस्य रथं तत्र एव स्थापयित्वा यत्र स्थापितं तत्र एव स्थापित्वा स उक्तं किं कुरून् पश्यतु अग्रे विशेषता किमस्ति अर्जुनेन तदेव दृष्टमस्ति कुरूनेव दृष्टवान् सः बान्धवान् एव दृष्टवान् मम पुत्रः पौत्रः पुत्रसमानः पौत्रसमानः द्रोणः भीष्मः अनन्तरं पौत्रसमानाः एते सर्वे कौरवः एव कुरुवंशजाः एव एतान् सर्वान् एव सः दृष्टवान् अत्र कृष्णस्य योजनम् आसीत् वा कृष्णेन एतत् सर्वस्य व्यवस्था कृतमासीत् वा एते सर्वे प्रश्नाः एव एतस्य प्रश्नायाः उत्तरं किमपि प्रश्नस्य उत्तराणि कुत्रापि न भवितुम् अर्हति प्रश्नाः एव भवन्ति उत्तराणि न भवन्ति किमर्थं कृष्णस्य मनसि किमस्ति इति वक्तुं को वा शक्नोति सः किमस्ति अप्रमेयः अतः तस्य मनसि किमस्ति इति कोऽपि वक्तुं न शक्नुवन्ति अतः प्रश्नाः भवन्ति तस्य प्रश्नस्य अन्वेषणं वयं किं कुर्मः कृष्णस्य मुखे एक मृदुहासः अस्ति मृदुहासः तत्र एव वयं प्रश्नं कर्तुं शक्नुमः तस्य एव चिन्तनम् एव वयं कर्तुं शक्नुमः अतः वयं कृष्णस्य चिन्तनम् एव कुर्मः वयं कृष्णस्य वचनं गीता अस्ति गीतायां तेन किम् उक्तम् अस्ति तानि वचनानि यानि सन्ति
तस्य विषये वयं चिन्तनं कुर्मः। कृष्णस्य चिन्तनं, कृष्णस्य वचनचिन्तनं तावदेव कुर्मः। अस्तु, कृष्णार्पणमस्तु। तावदेव। धन्यवादः महोदय। धन्यवादः। धन्यवादः आचार्य, बहु सम्यक् रीत्या धन्यवादः भवान् धन्यवाद महोदय। धन्यवाद। अन्यत् किमपि इदानीं प्रश्नं इदानीं कुर्वन्ति सर्वे चेत् जानीयुः अहं किमर्थं महोदयम् आहूतवान् इति। आम् आम् इदानीं कापि शङ्का अस्ति चेत् पृच्छन्तु महोदय। एतस्य विषये यत् अहम् उक्तं तस्य विषये किमपि अन्य दृष्टिकोणम् अस्ति चेत् तदपि वदतु, किञ्चित् चर्चा कुर्मः। महोदय, हा, अस्त्र तथा शस्त्र मध्ये भेदः कः अस्ति? शस्त्र इत्युक्ते यत् हस्ते धृत्वा वयं कुर्मः तत् शस्त्र अस्ति। शस्त्र यत् गच्छति बाणं शरं गच्छति तद् अस्ति अस्त्रः। अस्त्र ओके, क्षिपति। धन्यवादः। अस्त्रमध्ये किञ्चित् मन्त्रस्य अपि योजना भवति। भवितुमर्हति। केवलं शस्त्र इत्युक्ते केवलं तलवार् वा धनुः वा बाणः। दिव्यास्त्राणि ये सन्ति तत्र ते सर्वे मन्त्रेण आरोपितः। सामान्य बाण अपि अस्त्र एव। मिसैल् इत्युक्ते अस्त्रः। आमां मिसैल् अस्त्र एव। अन्या कापि शङ्का अस्ति चेत् पृच्छन्तु। वा किं मतमपि अस्ति तर्हि वत्सला भगिनी किं वक्तुम् इच्छति? न, अहं प्रष्टुम् इच्छामि। अर्जुन यदा समस्यानाम् आवलिं करोति, श्लोक 40 अग्रे कुलक्षये प्रणश्यन्ति इति समस्यानाम् आवलिं वदति। तत्र विशेषतया सः किमर्थं वर्णसङ्करः जायते इति, वर्णसङ्करः इति तत्र बलं विशेषतया किमर्थं वदति? तत्र वर्णव्यवस्थाया किमपि अस्ति वा, अथवा किं वर्णसङ्करः इति विशेषतया? वर्णसङ्करः तत्र तदेव अस्ति किल। अग्रे कुटुम्बस्य परिस्थितिः कीदृशा अस्ति, सर्वे ये महिलाः ये सन्ति तेषां परिस्थितिः का अस्ति, तेषां ग्राहस्थ्यम् अन्यवर्णैः सह यदा भवति तद् वर्णसङ्करः एव अस्ति किल। तेषां विवाहः अपि अन्यैः सह भवितुमर्हति। ये पतिविहाय ये सन्ति ते सर्वे धर्म रीत्या युद्धं जीवनं यापयन्ति इति वयं वक्तुं शक्नुमः। केषां सम्बन्धः तत्र अन्यवर्णैः सह भवितुमर्हति, तत्र किं भवति? वर्णसङ्करः एव। तदेव वर्णसङ्करः। अन्यत् किमपि अस्ति वा? भवती वदतु। तदेव भवतु, वदतु। भवत्याः मनसि अन्यत् किमपि अस्ति चेत् कृपया वदतु। न, अन्यत् नास्ति, अहं चिन्तयन्ती अस्मि। तत्र तावत् महती सामाजिकसमस्या विषये, सामाजिकसमस्या एव, तदेव सामाजिकसमस्या। तत्र वर्णधर्मस्य पालनम् अग्रे न भविष्यति। तेन सर्वत्र दोषयुक्तजीवनं सर्वे यापयन्ति। अत्र वर्णव्यवस्था इति विषये, वर्णव्यवस्था इत्युक्ते अत्र जन्मना न कर्मणा कोऽपि ब्राह्मणः भवति वा क्षत्रियः भवति, तत्र जेनेटिक् प्रीडिस्पोजिशन् अस्ति इति, न केवलं जन्मना एव। तद् जातिभेद इति अस्माकं चिन्तनं न भवेत् तत्र। कोऽपि श्रेष्ठः कोऽपि कनिष्ठः इति नास्ति। कनिष्ठः इति नास्ति। तत्र किमस्ति? रक्तदोषः भवति इति। रक्तः तत्र किं प्यूर् रक्तः न भवति। क्षत्रियस्य रक्तः प्यूर् रक्तः न भवति। तदा तस्य तदैव रक्तसङ्करः सङ्क्रमण। आचार्य, एकः आङ्ग्लशब्दः अस्ति एड्मिक्स्चर् भवति न? भवेत्। पुरुषोत्तम महोदय किं पृष्टुमिच्छति? महोदय, अहं वदामि किं।
वदतु वदतु आम् महोदय। मम किञ्चित् चिन्तनम् अस्य उपरि किञ्चित् भिन्नम् अस्ति। वर्णसङ्करः इत्युक्ते अहं किं चिन्तयामि, यथा युद्धं भवति, बहवः जनाः तत्र म्रियन्ते, तर्हि बहवः विधवा विधवा एव शब्दः अस्ति किल संस्कृते, विधवाः भविष्यन्ति, तर्हि अनन्तरं पुरुषाः न सन्ति किल। तर्हि यथा वयं कदा कदा शृण्मः, तर्हि तस्य देवरेण सह वा अन्येन सह विवाहः जातः, तदपि वर्णसङ्करः एव। तदेव अस्ति किल, पूर्वतनकाले तस्याः तदेव बहु सम्यक्। केवलं जाति अथवा यथा अधुना वयं पश्यामः, केचन ब्राह्मणाः सन्ति, केचन अन्यजातीयाः सन्ति वा केचन अन्यजातीयाः, तादृशानां चिन्तनं प्रायशः तत्र नास्ति इति मम चिन्तनं। यदा पुरुषाः एव न सन्ति, तर्हि कस्य केन सह वा विवाहः भवितुम् अर्हति। तर्हि एकः एव पुरुषः प्रायशः बहवः स्त्रीणां सह स्त्रीभिः सह विवाहं करिष्यति, तदपि वर्णसङ्करः। साङ्केतिकरीत्या मया उक्तमासीत्, तेषां ग्राहस्थ्यस्य विषयः किं भवति। ग्राहस्थ्यम् इत्युक्ते तदेव अस्ति किल, ते गृहस्थजीवनं कैः सह कुर्वन्ति, तेषां कुटुम्बे कोऽपि न भवन्ति, पुरुषाः न भवन्ति, परन्तु पुरुषाः ब्राह्मणवर्णे भवितुमर्हति, शूद्रवर्णे भवितुमर्हति, अन्यशूद्र न कृतमस्ति वैश्यवर्णे, वैश्यानां वर्णे अपि भवितुमर्हन्ति। तत्र सर्वे पुरुषाः सन्ति, तैः सह तेषां सम्बन्धं भवितुम् अर्हति। तदेव उक्तमासीत्, ग्राहस्थ्यम् इति एवं साङ्केतिकरीत्या मया उक्तमासीत्। तदेव अत्र भवत्याः चिन्तनं यत् तदेव मम चिन्तनं। तत्र एव वर्णसङ्करः, तावदेव। सर्ववर्णे दुष्टः अपि आसीत्, सज्जनः अपि आसीत्। स्त्री असहाय्यम् अभवत्, तत्र रेपः अपि अभवत्। तेषां रक्षणं कर्तुं कुटुम्बे कोऽपि न भवन्ति। तत्र सर्वत्र महिलायाः दोषः एव इति वक्तुं न शक्नुमः। विवाह बाह्य सम्बन्ध अभवत्, अतः सन्तति कोलाहलं, कुलस्य दोषः भवति, कोलाहलम् अभवत्। क्षम्यतां महोदय, अहं किञ्चित् वक्तुम् इच्छामि। वदतु महोदय, वदतु वदतु। तत्र अग्रे एक श्लोकः अस्ति, तत्र उत्तरार्धः अस्ति, चातुर्वर्ण्यं मया सृष्टः गुणकर्म विभागशः। अत्र स्पष्टतः अत्र अस्ति कि तत्र वर्णव्यवस्था अस्ति, परन्तु तत्र कंपल्शन इत्युक्ते नास्ति। केवल शूद्रस्य पुत्र शूद्र एव भवति वा, क्षत्रियस्य पुत्र क्षत्रिय एव भवति वा, क्षत्रिय अपि ब्राह्मण भवितुम् अर्हति, तत्र तस्य तपस्या वा तस्य रुचिः भवति। तत्र वर्ण रूपान्तर भवति। तत्र वर्णसङ्कर इत्युक्ते वयं न वदामः। तस्य वयं किञ्चित् सामान्य अर्थमेव स्वीकुर्मः। तत्र ब्राह्मणः अस्ति, सः शूद्रः प्रथमः आसीत्, अनन्तरं ब्राह्मणः आसन् वा, अतः ब्राह्मणः आसीत्, तस्य व्यवहारेण सः शूद्रः वा वैश्य वा तदस्ति एव। परन्तु अत्र किम् अस्ति, अत्र प्रामुख्यता किमस्ति, अस्माकं समाजे ग्राहस्थ्यस्य केचन क्रमाः सन्ति। एकस्य विवाहः तस्य वर्णे एव भवेत्, तस्य ग्राहस्थ्य तत्र एव भवेत् इति धर्मः अस्ति। परन्तु तत्र किं धर्मस्य अतिक्रमणं भवितुम् अर्हति। तेषां सम्बन्धः अन्यवर्णैः सह भवितुम् अर्हति। अन्यवर्णैः सह ग्राहस्थ्यम् इत्युक्ते वर्णसङ्करः। तदेव तावदेव तस्य अर्थः तत्र। तर्हि इदानीं जनाः तस्य
किं कुर्वन्ति महाभारते हिन्दू जीवनपद्धत्याः वर्णपद्धतिः अस्ति, जातिव्यवस्था अस्ति, जातिव्यवस्था अस्ति, तत्र निष्कासनम् आवश्यकमस्ति, निष्कासनम् आवश्यकमस्ति। तत्र किञ्चित् भिन्नार्थः ते स्वीकृतमस्ति, तद् वस्तुस्थितिः नास्ति तथा। यदा कालक्रमेण अस्माकं चिन्तनस्य परिवर्तनम् अपि भवेत्, तदस्ति किम् अस्ति, सत्यम् इत्युक्ते किम्? सत्यं कालातीतः न, सब्जेक्टिव् अस्ति, तत्र किम् ऑब्जेक्टिव् इति नास्ति। अद्य एकः सत्यः एकं सत्यम् अस्ति, कालान्तरे तत् सत्यं सत्यं न भवितुम् अर्हति। तत् विचारः विचारस्य परिवर्तनं चिन्तनं तथैव भवेत् अग्रे। एषः एव तत्र सत्यम् आसीत् तदेव अत्र न। समाजे ये गुणाः सन्ति, वैल्यू इति वदामः, तस्य वैल्यू यत् अस्ति, तस्य गुणधर्मः अस्ति, तस्यापि परिवर्तनं भवति एव। अत्र वयं वर्णभेदः किं वदामः, तेषां चिन्तनस्य उपरि कुर्मः, तेषां व्यवहारः कथमस्ति कुर्मः, जन्मतः न। वयं तस्य विचारः किम् अस्ति, सम्यक् विचारधारा अस्ति चेत्, सम्यक् विचारधारा अस्ति, स जीवनं सम्यक् रीत्या यापयति, सर्वत्र किं भवति एतस्य विते, तदस्ति सात्विकविचारः अस्ति किल। यस्य सात्विकविचाराः सन्ति सः ब्राह्मणः एव। सम्यक् एवं वदामः। तदेव कृष्णेन किम् उक्तवती, गुणधर्मस्य आधारेण एव तेन कृतमासीत् भेदः। अत्रापि वयं गुणधर्ममेव पश्यामः। अतः यत्र विवाहाः भवन्ति, सम्बन्धाः भवन्ति, तैः सह यदा भवति, विचारधारायाः अन्वयः यदा भवति, तदा एव जीवनं सम्यक् भवितुम् अर्हति। विचारे यदा तुलना न भवति, न्यूनाधिकं यदा भवति, जीवने तत्र समस्या भवितुम् अर्हति। तावदेव कारणम्। बहु विशालः अस्ति एतत् विचारः महोदय। आमामामाम्, उदात्तविचारः अस्ति, बहु उदात्तविचारः अस्ति। जनाः न चिन्तयन्ति, तदेव ते कुर्वन्ति तादृशं। तदेव कृष्णेन उक्तमस्ति, एते मूढाः, येषां सम्यक् ज्ञानं नास्ति, ते सर्व मूढाः। तदेव कृष्णेन उक्तमस्ति। यावत् पर्यन्तं तस्य ज्ञानस्य अवगमनं न भवति, तावत् परं तेषां व्यवहारः एवमेव भवति। पुरुषोत्तम महोदय किं पृष्टुमिच्छति? म्यूट् कृत्वा। अभवत् महोदय, सम्यक् स्पष्टीकरणं लब्धम्। धन्यवादः महोदय। अस्तु महोदय, धन्यवादः। अस्तु अस्तु, समापयामः। अन्यत् किमपि नास्ति चेत् अत्र अहं धन्यवादान् व्यवहरामि महोदय। तस्य किमपि आवश्यकता नास्ति। अहमपि क्षमा यापयामि कि गते वर्गे अहम् आगन्तुं न शक्नोमि, प्रमादः जातः अस्ति। इदानीं किञ्चित् विलम्बेन आगतवान्। किञ्चित् मम शीता खास एतस्य किञ्चित् त्रस्तः अस्मि, अतः किञ्चित् विलम्बः जातः, क्षन्तव्यः। शैत्यं तु अस्ति एव, अतः किञ्चित् स्वास्थ्यस्य रक्षणम् आवश्यकं। भवतः कृते अनन्तरं पुनः 7 दिनानि तत्र आगन्तव्यानि सन्ति। अस्तु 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 महोदय, मिलामः। अस्तु, वयम् अग्रे। धन्यवादः महोदय। अस्तु, साधयामि। सर्वेषां कृते धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवाद महोदय। धन्यवादः। धन्यवाद महोदय। अस्तु, वयं तस्य व्याकरणविषयं किञ्चित् अग्रे नयामः, तेन प्रथम अध्यायस्य समाप्तिः भविष्यति। तर्हि एतावत् वयम् इदानीं पर्यन्तं वयं तस्य प्रथमे अध्याये भगवान् किं वदति, किं वक्तुम् इच्छति वा एतत् सर्वं वयं दृष्टवन्तः एतावत् पर्यन्तं। पुनः व्याकरणविषये सन्धिविषये वयं दृष्टवन्तः। इदानीं वयं
कृदन्तानां विषये सर्वे पश्यामः। महोदय शङ्कास्ति सन्धिविषये हा, हा. पृच्छतु। पृष्ठसंख्या 7 तत्र सर्वत्र सकारः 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 भवति। एकनिमिषम्. भवान् उक्तवान् श्लोकक्रमाङ्कं वदतु. पृष्ठक्रमाङ्क 7 न पृष्ठं न, श्लोकक्रमाङ्क. श्लोकक्रमाङ्क 1 1.6. 1.6 16 व 6. 6 हा, हा. हा. किं? भवान् वदामि युयुधानस् भवति। हा. तत्र अत्र सर्वत्र विराटस् द्रुपदस् दृष्टकेतुस् काशीराजस् अत्र भवति वा? सर्वत्र सकारः सकारः तत्र भिन्नमस्ति. उपरि किमस्ति? विसर्गसन्धि रेफा उकारः गुणः. अत्र किं? युयुधान युयुधानस् युयुधानर् युयुधानो इति अभवत् किल? अत्र विराटश्च. अत्र किमस्ति? प्रथमं विराट इति प्रातिपदिकं. विराट इति प्रातिपदिकस्य सुप्रत्ययान्त विराटस् भवति. अनन्तरं ससजुषोरुः इति सूत्रेण विराटर् भवति, रेफः भवति. अनन्तरं परमसानयोर्विसर्जनीयः इति एकं सूत्रमस्ति. विसर्ग रेफस्य अग्रे यदि अवसानम् अस्ति, कोऽपि व्यञ्जनं वा स्वरः नास्ति वा तत्र खरवर्णः अस्ति. खरवर्णः इत्युक्ते कठोरव्यञ्जनं क ख प फ च छ तादृशं यदि अस्ति तर्हि तस्य रेफस्य विसर्गः भवति. अतः विराटः इति अभवत्. प्रथमं विराट आसीत्, विराटस् अभवत्, विराटर् भवत् आणि विराटः इति अभवत्. अधुना अनन्तरं तस्य अग्रे चकारः आगच्छति. तत्र विसर्जनीयस्य सः इति एकं सूत्रमस्ति. पुनः विसर्गस्य पुनः सकारः भवति. अतः पुनः सकारः आगच्छति. अत्र सकारः केन क्रमेण आगच्छति? प्रथमः सकारः तु विभक्तिप्रत्ययस्य योजनेन अभवत्. तत्र प्रथमं तु सुप्रत्ययस्य योजनं कृत्वा सु इति पुनः तस्य स इति भूत्वा विराटस् इति अभवत्. तत्र सकारः भिन्नः. युयुधानस् शूरस् शूरा तत्र शूरः भिन्नः तादृशम् अभवत्. प्रथमं सकारः, अनन्तरं सकारस्य रेफः अभवत्. विराटस् विराटर् पुनः विराटः इति विसर्गः अभवत्. इदानीं विसर्गस्य पुनः सकारः अभवत्. अतः तत्र सकारः, तत्र तस्य सूत्रमस्ति खरवसानयोर्विसर्जनीया इति सूत्रेण विसर्गः अभवत् आणि विसर्जनीयस्य सः म्हणजे विसर्गः यत् अस्ति तस्य सकारः आदेशः कदा भवति? अग्रे अत्र किं भवति? कदा कदा भवति तत्र? तर्हि प्रथमं तत्र एते वर्णाः चु टु टु एते यदि भवन्ति तर्हि एव तद् भवति. च वर्ग ट वर्ग तथा त वर्ग अस्ति, तदेव सकारः तस्य भवति. पुनः किं भवति? च वर्गः अस्ति अग्रे च, तर्हि पुनः ष्टुत्वं भवति. प्रथमं तु सकारः अभवत्. विराट केन क्रमेण गच्छामः? विराट विराटस् विराटर् विराटः विराटस् पुनः विराटस् आणि पुनः तत् सः अस्ति, तस्य ष्टुत्वं भूत्वा श भवति, विराटश्च इति. आम् आम्. यत्र यत्र विसर्गः अस्ति तत्र तत्र प्रथमतः सकारः भवति सुप्रत्ययेन. ये मनसि स्थापनाम् आवश्यकी. धन्यवादः. अस्तु, किञ्चित् अग्रे गच्छामः. अत्र का विभक्ति अस्ति तत् दृष्ट्वा सकारः भविष्यति किल? सर्वत्र सकारः न भविष्यति. प्रथमा विभक्ति अस्ति चेत् द्वितीया विभक्ति अस्ति चेत् विराटं भवति, विराटेन भवति, विराटाय भवति.
तत्र सन्धिः न सन्धेः प्रसक्तिः एव न भवति। प्रथमविभक्ति अस्ति तदा एव सकारः तत्र सुप्रत्ययेन भविष्यति। प्रत्ययेन। अस्तु, अतः अत्रापि विराटेन च अस्ति चेत् तत्र सन्धिः न भवति। विराटः अस्ति अतः एव सन्धिः भवति। विराटः च अस्ति अतः एव एतत् विसर्जनीयस्य सः इति सूत्रस्य प्रसक्तिः। अस्तु, अग्रे गच्छामः। आमाम् आमां कृतप्रत्ययस्य विषये किञ्चित् पुनः ततः गत्वा कृतप्रत्ययः 40+100 धातु अधिक कृत् प्रत्ययः कृदन्त भवति। आहत्य 2000 औपदेशिकधातवः, अतिदेशिकधातवः तु बहवः बहवः बहवः। तत् स्वातन्त्र्यं पाणिना अस्माकं कृते दत्तमस्ति। तर्हि किन्तु नियमानां योजनां कृत्वा तत्र सर्वाणि कृदन्तानि प्रातिपदिकसंज्ञानि भवन्ति, प्रातिपदिकम् एव भवति। पुनः विभक्तिप्रत्ययस्य योजनेन एव सुबन्तं भूत्वा एव वाक्ये गन्तुं शक्नोति, अन्यथा न। सर्वे कृतप्रत्ययाः सर्वेभ्यः धातुभ्यः सर्वासु अवस्थासु न विधीयन्ते। अतः एव अस्माकं किं पाणिनि महोदयः शत्रुरूपं स्वीकरोति अस्माकं कृते। किमस्ति तत्र पाणिनिना नूतनायाः भाषायाः निर्माणं न कृतमासीत् तदा। अन्यथा ईदृशानि बहूनि सूत्राणि न अभविष्यन्। तर्हि तदा किम् अभवत्, या भाषा तदा तत्समये आसीत् तस्याः भाषायाः कृते एव पाणिनि महोदयः किं व्यवस्थां कृतवान्। किं तत्र इतः परं तत्र परिवर्तनं न भवेत्। एतावद् यद्यदस्ति तत् सर्वं वयं स्वीकुर्मः, अनन्तरं तत्र परिवर्तनं न भवेत्। अतः सूत्राणाम् अष्टाध्यायी इति ग्रन्थस्य रचना अभवत्। 400 सूत्राणि तत्र सन्ति। तत्र किं भवति, प्रथमम् एकं सूत्रमस्ति, तत्र अधिकारसूत्रमस्ति। अधिकारसूत्रतः अनन्तरं तत्र योजनासूत्रं, प्रक्रियासूत्रमपि अस्ति, प्रक्रियासूत्राणि अपि सन्ति। तत्र कुत्र आदेशः करणीयः, कुत्र लोपः करणीयः, कः धातुः अस्ति चेत् किं करणीयम् इति सर्वं प्रक्रियाविषयकं सूत्राणि अपि सन्ति। पुनः तत्र कस्य प्रत्ययस्य योजना तत्र करणीया इति अपि अस्ति। पुनः तत् कृत्वा तत्तु औत्सर्गिकं सूत्रं वदन्ति, बेसिक् सूत्र। तस्य अपवादसूत्राणि अपि सन्ति। पुनः अपवादस्य अपवादः अपि अस्ति। अतः एतत् सर्वं क्लेशाय भवति अस्माकं कृते। तर्हि तस्य कृते यदि अन्यत् किमपि वयं न कुर्मः, केवलं व्याकरणम् एव कुर्मः, तर्हि अष्टाध्यायी इति ग्रन्थस्य यदि पूर्णतया अध्ययनं कुर्मः तर्हि तत् शक्यमस्ति। तर्हि अनन्तरं वयं ज्ञातुं शक्नुमः एतत् अपि किमर्थम् एतत् सर्वं भाषा शुद्धा अस्ति वा न। कोऽपि यदि वदेत् कि एतत् असाधु किमर्थं, कोऽपि यदि वदेत् असाधु नास्ति, वयं तु तादृशमेव वदामः इति यदि कोऽपि यदि पुणेकरः वदति अतः एव शुद्धम् अस्ति वा। पानी इति एव शब्दः अस्ति, पाणि इति नास्ति। लोनी इति वदन्ति, लोणी इति न। पानी, लोनी, आनी एक एव योग्यम्, आणी इति न अयोग्यं। पानी, लोनी, आनी, कंपनी तादृशं ते वदेयुः। किमर्थम् एतत्, वयं तु एतदेव वदामः, एतदेव शुद्धं। किमर्थम् एतत् अशुद्धं, पुणे महोदयः वदन्ति अतः केवलं योग्यं वा। अतः तत्र किमपि तु प्रामाण्यं भवेत्। अतः तत्र प्रमाणः कः तत्र, अतः एतानि सूत्राणि सन्ति कि एतत् अत्र असाधु अस्ति, एतत् एषः प्रयोगः असाधु, एषः प्रयोगः साधु इति वक्तुं तत्र किं वदामः,
यथा यत्र अस्माकं किं न्यायशास्त्रे अपि न्यायः तत्र सह इदानीम् अस्माकं किम् अस्ति घटना किमर्थमस्ति तत्र सर्वं लिखितमस्ति एतत् योग्यम् एतत् अयोग्यम् एतत् कोऽपि वदेत् मार्गतः वामतः एव गन्तव्यं दक्षिणतः न गन्तव्यं किमर्थं कः वदति अहं तु नित्यं दक्षिणतः एव गच्छामि तर्हि किमर्थम् एतद् योग्यं तदर्थमस्ति कानूनव्यवस्था तादृशी व्यवस्था अस्ति न्यायव्यवस्था तदर्थं तत्रापि न्यायामध्ये सुद्धा भरपूर कलमं घातलेली आहेत 304 कलम 302 कलम 300 वगैरे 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 एतत् तादृशमेव तेन एव वक्तुं शक्नोमि एतत् न्याय्यं वा अन्यायम् अतः पाणिनिना अपि एतत् कृतमस्ति कार्यं किं शुद्धं किम् अशुद्धं किं साधु किं साधु किमर्थम् एतत् कृतम् एषा व्यवस्था कृता अतः एव तत्र संस्कृते परिवर्तनं नाभवत् अन्यासु सर्वासु भाषासु परिवर्तनानि अभवन् मराठीमध्ये अपि ज्ञानेश्वर महोदयेन अस्माकं कृते मराठीमध्ये गीतायाः अनुवादः कृतः किन्तु वयं ज्ञानेश्वर महोदयस्य मराठीं न इदानीं ज्ञातुं न शक्नुमः तत्र मराठीमध्ये परिवर्तनम् अभवत् किन्तु संस्कृते कदापि परिवर्तनं नाभवत् किमर्थम् एषः पाणिनिमहोदयः तस्य कारणः अस्ति तर्हि तेन एव एतत् सर्वं कृतमस्ति नियमबद्धं कृतमस्ति तेन किं साधु किम् असाधु इति वदामः एतत् असाधु यत् साधु अस्ति तस्य एव उपयोगः करणीयः किन्तु तदर्थं किम् अभवत् तत्र प्रत्ययस्य कृते सूत्रमस्ति एषः प्रत्ययः एतस्य धातोः कृते भवेत् इति अस्ति किन्तु तदर्थं सूत्रमस्ति अस्माकं किं स्वातन्त्र्यं नास्ति किमपि तप्रत्ययं स्वीकृत्य कुत्रापि स्थापयतु इति नास्ति तस्य अर्थः अपि भवति तर्हि कृतप्रत्ययः त्रिषु अर्थेषु भवन्ति कृतप्रत्ययः किमर्थं धातुः तत्र अस्ति धातोः अर्थः अस्ति किन्तु तस्य परिवर्तनं कृत्वा धातोः परिवर्तनं प्रत्ययेन भवति प्रत्यय धातु अधिकप्रत्ययं कृत्वा अर्थपरिवर्तनं भवति तर्हि अत्र कृतप्रत्ययानां योजनेन तत्र क्रियायाः कारकार्थे भवति क्रियायाः भावार्थे भवति वा क्रियायोः परस्परसम्बन्धः दर्शयितुमपि भवति तर्हि कारकमित्युक्ते किं कर्तृकारकं तर्हि प्रथमं यदि वयं वदामः पच इति धातुः अस्ति तस्य अक् इति प्रत्ययं यदि योजयामः नुल् इति प्रत्ययस्य योजनेन पाचकः इति भवति तर्हि इदानीं कर्तृकारकं भवति पचति इति क्रिया भवति किन्तु पाचकः इति कर्तृकारकं भवति तादृशमपि सर्वेषु अग्रे अग्रे पश्यामः करणकारकार्थमपि ल्युट् प्रत्ययः वयं जानीमः अग्रे तत्र गच्छामः तदा पश्यामः ल्युट् इति प्रत्ययं वयं किमर्थं कुर्मः संज्ञायाः निर्माणं कर्तुं विभज्य प्रयोगे वयं ल्युट् प्रत्ययस्य योजनं कुर्मः किन्तु अत्र अयनम् अत्र कर्ण इति अर्थे अस्ति अयते अनेन वा यानं याति अयते येन इति यानं यानी प्रवास केला जातो ते करणम् इति अर्थे अपि तस्य परिवर्तनं भवति अतः अग्रे अग्रे गत्वा एतस्य अत्र केवलम् उपस्थापनं करोमि क्रियायाः कारकं क्रियायाः भावः अपि अग्रे अच् तत्र घञ् इति प्रत्ययः अस्ति अच् इति तस्य अपवादसूत्रमस्ति तादृश घञ् अच् अप् एते सर्वे प्रत्ययाः तत्र सन्ति ते भावार्थे सन्ति भाव इत्युक्ते क्रियायाः भावः दर्शयन्ति न के अन्यत् किं न तर्हि उदाहरणार्थं पचति इति एवं धातुं स्वीकुर्मः पचति इति तस्य घञ् प्रत्ययान्त पाकः भवति म्हणजे स्वयंपाक करणे आणि स्वयंपाक यातला फरक होतो तो स्वयंपाक करण्याचा स्वयंपाक हा फरक त्या घञ् प्रत्ययाने केला तो भाव असता त्या क्रियेचा भाव त्या क्रियायाः भावार्थ अपि अस्ति क्रिययोः परस्पर संबंधः अपि तर्हि कृत्वा त्वा प्रत्यय तुमुन् प्रत्यय ते सर्वे किं कुर्वन्ति द्वयोः क्रिययोः मध्ये सम्बन्धं दर्शयन्ति एका क्रिया भूत्वा
अनन्तरं द्वितीया क्रिया अभवत् इति कारणेन त्वा प्रत्ययस्य योजनं वयं कुर्मः। अहं गृहं गत्वा खादामि, अहं गृहं गत्वा अध्ययनं करिष्यामि, तत्र त्वा प्रत्ययस्य क्रिययोः द्वयोः क्रिययोः मध्ये परस्परं सम्बन्धं दर्शयितुम् अपि तदपि कृत् प्रत्ययः एव। त्वा प्रत्यय तुमुन् प्रत्यय क्रियायाः एतत् क्रियां कर्तुं हेतुः क्रीडार्थं क्रीडाङ्गणं गच्छति वा क्रीडितुं क्रीडाङ्गणं गच्छति, तत् तुमुन् प्रत्ययस्य योजनं कृत्वा तद् भवति। अतः कृत् प्रत्ययः त्रिषु अर्थेषु भवन्ति: कारकं, क्रियायाः भावः तथा परस्परसम्बन्धः। पुनः भिन्नेषु सन्दर्भेषु अपि भवन्ति। पुनः किं भवति, कृदन्तानां प्रयोजनानि कानि कानि नामरूपेण प्रयोगः भवति। तद् नाम भवति पाचक, पच इति क्रिया आसीत् प्रथमं, पचति, तस्य पाचक इति प्रातिपदिकं भवति नामरूपेण। विशेषणरूपेण अपि भवन्ति, भवतु शत्रुरूपं शानच् रूपं वा सर्वाणि तु विशेषणानि एव भवन्ति बहुत्र। पुनः अव्ययरूपेण अपि, अव्ययरूपेण पठित्वा पठितुम् आगत्य इति अव्ययानि अपि भवन्ति, तत्र परिवर्तनं न दृश्यते। पुनः इदानीमपि इदानीम् एव अहम् उक्तवान् महोदय अव्ययरूपेण इत्युक्ते परस्परसम्बन्धः एव खलु? परस्परसम्बन्धः इति न, परस्परसम्बन्धः अव्ययरूपेण इत्युक्ते परस्परसम्बन्धः इति न, अव्ययरूपेण इति भिन्नः विषयः। एतस्य उपयोगः अव्यय कृतप्रत्ययस्य योजनेन अव्ययानि अपि भवन्ति, अतः अव्ययरूपेण अपि शक्यमस्ति इति। अतः एतद् अव्ययं किमर्थमस्ति पठित्वा इति तु परस्परसम्बन्धं, क्रिययोः परस्परसम्बन्धं दर्शयितुम् एतत् त्वा तथा तुगुन् इति वा ल्यप् इति प्रत्ययाः सन्ति। तर्हि अव्ययरूपेण अपि तस्य उपयोगः। अव्ययम् इत्युक्ते पुनर्धम् इदानीमेव अहम् उक्तवान्, सुबन्तं वा तिङन्तं एव भवेत् पदम्, अव्ययं तत्र कथं गन्तुं शक्नोति, तत्र तु परिवर्तनं न भवति। एतस्य उत्तरं तस्य एकः अंशः अस्ति वा? किम्? परस्परसम्बन्धस्य एकः अंशः अस्ति केवलं। परस्परसम्बन्धः दर्शयितुं पठित्वा पठितुं प्रत्ययाः सन्ति, किन्तु तेन किं कस्य परिवर्तनं भवति, तस्य धातोः परिवर्तनं कुत्र भवति, अव्यये भवति। तत्तु विषयः भिन्नः। अहम् इदानीं किञ्चित् भिन्नं विषयं वदन् अस्मि। अव्यये तु विभक्तिप्रत्ययः नास्ति, सुबन्तं कथं तिङन्तं अहं तु उक्तवान् वाक्ये गन्तुं तु सुबन्तं वा तिङन्तं, अन्यत् किमपि नास्ति। अव्ययस्य स्थापना कुत्र करणीया? तस्य प्रश्नस्य तुमुन् त्वा प्रत्ययः तु अव्ययः एव सन्ति किल? अव्ययं अव्ययमस्ति, किन्तु सुबन्तम् अस्ति वा? सुबन्तं नास्ति, ते अव्यये सन्ति। सुबन्तं नास्ति चेत् वाक्ये कथं गन्तुं शक्नोति? प्रथमं तु अहम् एनं नियमं तु उक्तवान्, वाक्ये गन्तुं सुबन्तं वा तिङन्तम् इति एव पदमेव वाक्ये गन्तुं शक्नोति। द्वे क्रियायाः अन्वयः द्रष्टुम् अव्ययस्य प्रयोजनं कर्तुं शक्यते। न, मम प्रश्नः भिन्नः। अव्ययम् इत्युक्ते किम्? यत्र व्ययः न भवन्ति। लिङ्गवचन विभक्ति नास्ति, लिङ्गेषु भवति। तर्हि विभक्तिप्रत्ययः नास्ति, तर्हि सुप्रत्ययः नास्ति, सुबन्तं न भवति, वाक्ये कथं गन्तुं शक्नोति? तत्र द्वारपालः अस्ति, तत्तु पृच्छेत् सुबन्तम् इति अस्ति वा चिटिका, अन्यथा बहिर्गच्छतु, अन्ते मा गच्छतु वाक्ये। वाक्यमेलनं वाक्ये गन्तुमेव न शक्नोति किल? ड्रेस कोड ड्रेस कोड तर पाहिजे ना, वस्त्र नाही, वस्त्र कसं जाईल?
दोन वाक्य जोडायसाठी यांचा उपयोग होतो. नाही नाही, पण वाक्यात आहे ना, ते वाक्यात गेल्याशिवाय कसं त्याला जोडता येईल? पदम अस्ति सुबंतम नास्ति. किम? पदम नास्ति सुप तिङन्तं पदम ना, तरी पदम तु नास्ति. वाक्य कथं अव्ययम अस्ति. कथं गच्छति वयं न जानीमः महोदय, भवानेव वदतु. इथे चिन्तनं कुर्वन्तु, अनन्तरम् उत्तरं वदिष्यामि. हा, तर्हि प्रथमं तु पदम् अस्ति सुबन्तम् अनन्तरम् अव्ययं भवति. कथं? तस्य प्रत्ययः निष्कासितम्. निष्कासितं न, हा, किञ्चित् समीपे अस्ति भगिनी. परिवर्तनं, मॉडिफिकेशन. प्रत्ययः अस्ति एव, किन्तु तस्य अदर्शनं भवति. लोपः, अदर्शनम् अस्ति तत्र, किन्तु तत् वयं तस्य लोपः कृतः अस्ति. लोपः इत्युक्ते अत्र अदर्शनं कृतमस्ति, निष्कासनं न, अदर्शनं वयं द्रष्टुं न शक्नुमः. तत्र विभक्ति अस्ति एव, किन्तु समानरूपमेव भवति. तस्य एकम् उदाहरणमस्ति प्रत्येकं. प्रत्येकम् इति अव्ययीभावसमासः भवति. अव्ययीभावसमासे अव्ययमेव भवति. तर्हि प्रत्येकम् इति तस्य प्रत्येकम् इति यदि विशेषणरूपेण स्वीकुर्मः तर्हि प्रत्येकं बालकः तत्र गच्छेत्, प्रत्येकं बालकाः गच्छेयुः, प्रत्येकं बालकम् आह्वयतु, प्रत्येकेन न, प्रत्येकं बालकेन अत्र आगन्तव्यं, प्रत्येकं छात्रेण अत्र आगन्तव्यं. प्रत्येकमिति अपि अव्ययं भवति. किमर्थं? तत्रापि विभक्तिप्रत्ययाः सन्ति, किन्तु तस्य अदर्शनं भवति. केवलं तृतीया विभक्ति तथा सप्तमी विभक्ति कृते विकल्पेन शक्यमस्ति. प्रत्येकेन बालकेन इति अपि साधु, प्रत्येकं बालकेन इति अपि साधु, प्रत्येकस्मिन् वर्गे वयं चर्चां कुर्मः इति अपि साधु, आणि प्रत्येकं वर्गे वयं कुर्मः इति अपि साधु. तत्रापि तर्हि सूत्राणि सन्ति किम तत्र वक्तुं. तर्हि अव्यय इति अपि अव्ययमिति अपि सुबन्तम् एव. सुबन्तेन विना वाक्ये प्रवेशः नास्ति. स्पष्टं महोदय? अत्र क्रियायाः कारकं, क्रियायाः भाव, क्रियायोः परस्परसम्बन्धं श्लोकसङ्ख्या 1.14 अत्र दिव्यौ दिव् योगयत् भवार्थे दिवि भवो. भवार्थे इत्युक्ते किं? कृदन्त नहीं, तद्धितान्त अस्ति. क्षम्यतां. भिन्नः विषयः. इति प्रत्ययः भिन्नः. तत्रापि पश्यामः अग्रे अपि. सा अपि एका वृत्तिः अस्ति, तस्य विषये इदानीं पश्यामि, वदामि. समयः अस्ति? कः समयः जातः वा? नहीं, कृदन्ते अपि नमूल् आगच्छति. नमूलः तस्य विषये वदामि अनन्तरं. नमूल् इति अपि प्रत्ययः, तेनापि अव्ययं भवति. सिंहनादं करोति इति तस्य विषये किञ्चित् अग्रे अधिकं वदिष्यामि. नमूल् प्रत्ययः. वादनं, गायनं. सिंहनादं करोति, बालवादं करोति. राहुल गान्धी महोदय बालवादं करोति. तथैव तादृशं तत्रापि नमूल् प्रत्ययः अस्ति. तस्य विषये भिन्नम् अस्ति न? नूल् प्रत्यय नमूल् प्रत्यय भिन्न अस्ति न? नमूल् इति भिन्नः. नमूल् प्रत्ययः अस्ति तत् भिन्नः. भावेर्थे अपि भावेर्थे एव अस्ति. क्रियायाः भावः इति विषये. विधिलिङ्गलकारस्य अर्थेन अपि भवति. तव्यतनीयर् प्रत्ययः कृत्यः इति विषये किञ्चित् करोमि. तत्र विधिलिङ्गलकारस्य अर्थेन अपि भवति. करणीयं, पठितव्यं. तर्हि विधिलिङ्गस्य आवश्यकता न भवति अस्माकं कृते. कर्तरिकारके विहितः कृतप्रत्ययः णुल्, तृच्, ल्यु, निनि, अच् एते सर्वे प्रत्ययाः किं कुर्वन्ति? कर्तृपदस्य निर्माणं कुर्वन्ति. पाचकः, गायकः, णुल् प्रत्ययः. तृच् प्रत्ययः कार्यकर्तृ, कार्यकर्ता, पितृ, पिता, तत् सर्वं तृच् प्रत्ययः. पिता विहिताः इत्युक्ते किम्? किम्?
विहिताः हा, विहिता म्हणजे निर्दिष्टा, निर्दिष्टः स्थापिता, स्थापिता, कर्तरी कारकासाठी नेमलेले वृत्तप्रत्यय यांनी ल्यून् नीन् ञचः इति अपि सूत्रमेकमस्ति, तस्य विषये पश्यामः। अस्माकमस्ति अग्रे जनार्दनः इति विषये तत्र ल्यू इति अस्तु, तस्य विषये तत्र गत्वा इदानीं केवलं किं वदामि, विहङ्ग किं मैक्रोस्कोपिक् एरियल् व्यू पश्यामः। कृदन्तमिति विषये किं कर्तरिकारके विशिष्टस्य उपपदस्य उपस्थितौ विहितः कृत्प्रत्ययः इति कर्तरिकारके। पुनः तत्र उपपदसमासः अस्ति। एते प्रत्ययः कुत्र कुत्रचित् यदि तत् उपपदम् अस्ति चेदेव, अतः उपपदसमासविषये अपि अधिकं स्पष्टीकरणम् अहं करिष्यामि अनन्तरं। तथापि भिन्नः विषयः उपपदसमासः इति वयं न दृष्टवन्तः GP1 मध्ये, तर्हि उपपदसमासः इति अपि एकः भिन्नः, गतिसमासः उपपदसमासः इति, तस्य विषये अनन्तरं वयं स्वीकुर्मः एकं सत्रं। भूतकालस्य निर्देशार्थमपि भवन्ति। तवतु कानच् वसु एते प्रत्ययाः सन्ति। वयं प्रत्ययद्वयं जानीमः, तथा तवतु, तेन किं भवति, अर्थपरिवर्तनं किं भवति, किन्तु तत्र भूतकालस्य निर्देशः भवति। तत् क्रियापदं नास्ति। गतः, पठितः, पठिता इति सर्वं तिङन्तः नास्ति। तत् किमस्ति, तत् किं नामपदमेव अस्ति, विशेषणमेव अस्ति, किन्तु तद् विशेषणं भूतकाल निर्देशार्थम् अस्ति। भूतकालस्य, वर्तमानकालस्य अपि निर्देशः भवति। शत्रु, शानच्, शानच् एते प्रत्ययाः किं कुर्वन्ति, वर्तमानकालस्य, वर्तमानकाले एव शत्रु प्रत्ययः भवति। अनन्तरं ताच्छिल्लिक, ताच्छिल्ये इति शब्दः अग्रे आगच्छति, तस्य विषये वदामि। स्वभावः तादृशः, ती एक त्याची नेहमीची सवय अशा पद्धतीने जर केलं तर तो ताच्छिल्ये हा शब्द पुढे येईल। ताच्छिल्ये तादृशः स्वभावः एव भवेत्, तदा एव तस्य किमपि धातोः कृते तादृशी क्रिया करणीया इति तस्य स्वभावः अस्ति चेदेव केचन प्रत्ययाः सन्ति ताच्छिल्ये, ताच्छिल्लिके इति तत्र शब्दः आगच्छति, तदा तस्य अर्थः एषः। इदानीं समयः जातः, अग्रिमे वर्गे वयं पश्यामः वृत्ति इत्युक्ते किम्। वृत्तिः महोदय, वियुक्ताः इत्युक्ते नहीं, विहिताः इत्युक्ते नियुक्ताः न? नियुक्ताः वा तस्य निर्दिष्टाः, किन्तु अधिकं योग्यमस्ति नियुक्ताः, नेमलेले न? भवतु, धन्यवादः। दर्शिका दर्शयतु महोदय, कृपया पुनः। एषा वा? आमां महोदय, ये आधीचं पण दाखवाल का? अस्ति वा? गेलं असेल ऐकायला, मी म्यूट काढलंय. नाही, घेतलं मी. पुढचं दाखवा प्लीज महोदय, कारण मी पाठवलंय। या सगळ्या स्लाइड्स ग्रुपवर पाठवाल का प्लीज? मी पाठवले आहेत, फक्त जी सेकंड स्लाइड आहे ना, जी ज्यांच्याकडे पूर्ण असेल त्यांनी ती कृपया पाठवा. मी अगोदर घेतलं होतं आणि सरांनी पुन्हा काहीतरी लिहिलं पुढे, तर ते मी घेतलं नाहीये चुकून. तर सेकंड स्लाइड पाठवा, बाकीच्या मी पाठवल्यात. ही सगळी पाठवीन तुम्हाला, नो प्रॉब्लेम. हा चालेल, धन्यवाद. धन्यवाद. अस्तु, अग्रे अस्माकं किं किं द्रष्टव्यमस्ति ते केवलम् अत्र वदामि। अनन्तरं समयानुगुणं किञ्चित् अधिकं वर्गं स्वीकृत्य एव, अन्यथा एतस्य आवश्यकता अधिकं नास्ति एव, किन्तु ये इच्छन्ति तेषां कृते किञ्चित् वर्गः, एक्स्ट्रा वर्गः आवश्यकः भविष्यति। तदा आवश्यकः अस्ति आचार्य, एक्स्ट्रा वर्ग आवश्यकः अस्ति। वयं सर्वे इच्छामः महोदय। अस्तु,
तर्हि पुनस्मारणम् आवश्यकम्। मध्ये एव कदाचित् वयं तत् समय भिन्न आवश्यकं महोदय। आं महोदय, समयस्य परिवर्तनम् आवश्यकं सर्वेषां कृते अग्रिमसप्ताह भिन्नवर्गाणां कृते। न किम् अस्ति, सर्वेषां कृते यत् सर्वं सुलभं न भवति कस्यचित् कृते तु भवति। किञ्चित् अहं वदामि किं किं वदामः अग्रे। महोदय 7:00 सार्ध 8:00पर्यन्तं सम्यक् अस्ति, अनन्तरं पश्यामः, अनन्तरं चिन्तनं कठिनः कुर्मः भवति। विषये। अस्तु, वृत्ति इत्युक्ते किं, काः वृत्तयः सन्ति, तत्र एतस्य किं तस्य विषये अग्रे पश्यामः। तस्य सामर्थ्यं किं, सामर्थ्यं नाम किं, तत्र कदा वृत्ति कदा भवितुमर्हति, एतत् सर्वं वृत्तिविषये। किमर्थं वृत्तिविषये? वृत्ति कृतप्रत्ययः कृदन्तः एव एका वृत्ति एव तद्धिते अपि एका वृत्ति एव। संज्ञा नाम किं, पुनः तत्र इतसंज्ञा इत्युक्ते किं, तर्हि कित् प्रत्ययः नित् प्रत्ययः इति विषये किम्, अनन्तरं तप्रत्ययः, अनन्तरं भिन्नाः प्रत्ययः। तप्रत्ययस्य विषये वयं तु जानीमः, अधिकं केवलं तत्र अधिकं न वक्तव्यमस्ति। अनन्तरं कृत्याः इति अत्र ये तप्रत्ययाः सन्ति ते एते। अनन्तरम् एतत् सर्वं वक्तव्यमस्ति, तर्हि तदर्थं किञ्चित् अधिकः वर्गः आवश्यकः। प्रथमे के कृत्याः, कृत्या इत्यपि भिन्नः विषयः अस्ति। वयं तु तव्यत् तव्यत् जानीमः, ये अनियर् अपि जानीमः। तव्यत् मध्ये किञ्चित् भेदः नास्ति। अनियर् तव्यत् इति वयं केवलं जानीमः। तत्र यत् क्यप् ण्यत् इति अपि प्रत्ययाः सन्ति, ते अत्र आगच्छन्ति। अत्रापि केवलं आचार्य तथा शिष्यः इति विषये। अनन्तरं वाक्यं ज्ञेयं चेयं शप्यं, तत्र एते प्रत्ययाः आगच्छन्ति, तस्य विषये पश्यामः। यत् क्यप् ण्यत् कदा किं कः प्रत्ययः। पुनः एतस्य विषये अपि एतस्य विषये किञ्चित् वदामि। कर्तरिकृत् इति सूत्रं वदति, कृतप्रत्ययानां योजनेन कृदन्ताः कर्तृपदस्य कृते केवलं सन्ति, किन्तु तस्य अपवादरूपेण तयोरेव कृत्य त खलर्थाः। एतत् सूत्रं किं वदति? कृदन्ताः प्रायशः कर्तृपदस्य कृते सन्ति। कर्तृपदस्य विशेषणं वा कर्तृपदम् एव निर्माणं कुर्वन्ति, किन्तु कृत्यप्रत्ययः तव्यत् अनियर् युव, ते कृत्यप्रत्ययः तथा तप्रत्ययः तथा खल् इति अर्थः प्रत्ययः, खल् प्रत्ययः, ते प्रत्ययः कर्मर्थे वा भावार्थे भवन्ति। ये कर्तृपदस्य कृते केवलं एतत् औत्सर्गिकं सूत्रम्, एतस्य अपवादसूत्रम् एतत् ह्या सूत्राने काय की सगळी कृदंत ही कर्त्याचं निर्माण करतात, कर्तृपदस्य किंवा कर्त्याचं, आणि कृत्य प्रत्यय कर्माचं साठी बनतात। कृत्य तथा त प्रत्यय खल, ह्याला पुन्हा अपवादसूत्रम् आहेत ती वेगळी। बस अत्र स्थगयामः, समयः जातः। तर्हि मध्ये एव कदाचित् वयं मिलामः। मम कृते समयः अपि द्रष्टव्यः अस्ति, इदानीं बहूनि कार्याणि सन्ति मम कृते, अतः मम सौकर्यमपि दृष्ट्वा इदानीं स्वीकुर्मः वा किञ्चित् अग्रे स्वीकुर्मः। इदानीं प्रबोधनवर्गस्य अपि योजना करणीया अस्ति, गीताजयन्ती अपि अस्ति, तस्यापि योजना करणीया अस्ति। एकं सम्भाषणशिबिरमपि मम कृते चालनीयमस्ति, अतः मम सौकर्यमपि द्रष्टव्यमस्ति कदा भवति इति शक्यं। महोदय स्थापयिष्यामि। महोदय, हँडआउट रूपेण प्रेषयामः, सौकर्यम् अभवत्। किं हँडआउट्स पहिल्यांदी असं त्याचं जसं देतात तसं। इदानीं किं करोमि, PDF माध्यमेन प्रेषयामि। यद्यत् इदानीम् अग्रे अपि ये विषयाः भवन्ति तत् सर्वं आगच्छन्ति। व्याकरणविषयः बहु साहाय्यं भवति। अस्तु, तर्हि स्थगयामः। शान्तिमन्त्रेण। धन्यवादः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्ति ॐ शान्ति शान्ति शान्ति। धन्यवादः। धन्यवाद महोदय। शान्ति।
धन्यवाद महोदय. धन्यवाद महोदय.